इति दृश्यते। नमस्ते गुरुवर्य। तर्हि अद्य ऋग्वेदब्राह्मणविषये अस्माभिः द्रष्टव्यमस्ति। तत्र ऋग्वेदस्य ब्राह्मणानि तथा आरण्यकानि येषां विषये आरण्यकानन्तरम् उपनिषदपि किञ्चित् दृश्यते अस्माभिः। तत्र पूर्वं ब्राह्मणशब्दार्थविवरणं करणीयमस्ति। ब्राह्मणम् इति शब्दस्य कोऽर्थः, तेषु कति विधाः भवन्ति, तद्विविधानि ब्राह्मणानि इत्युच्यते। अनन्तरम् अनुब्राह्मणम् इत्यपि किञ्चित् दृश्यते। एवं ऋग्वेदब्राह्मणेषु ऐत्रेयब्राह्मणं, कौशीतकीब्राह्मणम्, अनन्तरम् ऐत्रेय आरण्यकं, शाङ्खायन आरण्यकम्, अपि तु द्वयमेव अस्ति अद्यत्वे ब्राह्मणम्। एकं कौशीतकीशाखायाः, अन्यत् ऐत्रेयशाखायाः। वयं तु केवलम् अत्र ऐत्रेयब्राह्मणमेव पश्यामः। एतदपि सम्यक् विवृतम् अस्ति। तत्र मैसूरुनगरात् मुद्रितग्रन्थे सम्यक् सर्वं विद्यते। इतः परं तत्र ब्राह्मणशब्दार्थनिर्वचने एतत् ज्ञातव्यं, ब्राह्मणम् इति नपुंसकोऽयं शब्दः। ब्राह्मणशब्दः वेदभागं यदा द्योतयति तत्समये तदा नपुंसकलिङ्गे एव प्रयुज्यते। ब्राह्मणशब्दः ग्रन्थवाचकत्वे नपुंसकलिङ्गे प्रयुज्यते। ब्राह्मणं नाम संहितास्थमन्त्राणाम् आवश्यकसन्दर्भेषु विवरण प्रयोग पूर्व इतिहासादि विषय वर्णक वचन विशेषः। अतः तैत्रीय संहिता, ब्राह्मणं, सूत्रं, निरुक्तम् इत्यादि ग्रन्थेषु अस्य शब्दस्य प्रयोगः बहुलं लभ्यते। नपुंसकलिङ्गे एव उपयुक्तश्च। यथा तैत्रीय ब्राह्मणे उक्तम् एतद् ब्राह्मणान्येव पञ्चहवीगुंषि इति। एतद् ब्राह्मणानि, एतानि ब्राह्मणानि येषां ते मन्त्राः एतद् ब्राह्मणानि इत्युच्यन्ते। तत्र नपुंसकलिङ्गे प्रयोगः अस्ति इत्यर्थम् एतत् प्रदर्शितमस्ति। कोशेष्वपि एवं दृश्यते। मेदिनीकोशे नकारान्तशब्देषु ब्राह्मणशब्दः नकारे अन्तिमवर्णः नकारोऽस्ति। नकारान्तशब्देषु ब्राह्मणशब्दविषये ब्राह्मणं ब्रह्मसङ्घाते वेदभागे नपुंसकम्। तत्र ब्राह्मणशब्दः यदि पुल्लिङ्गः भवति तर्हि ब्रह्मसङ्घातः, ब्राह्मणानां समूहः ब्राह्मणम् इति वक्तुं शक्यते। अपि तु तत्र ब्रह्मजातिं द्योतयति। ब्रह्मसङ्घातः एकः। वेदभागे तु नपुंसक एव प्रयुज्यते। वेदभागे संहिता, ब्राह्मण, आरण्यक, उपनिषद् इत्यत्र नपुंसक एव प्रयुज्यते। ब्रह्मसङ्घात वेदभागसूचकसन्दर्भे ब्राह्मणशब्दः नपुंसकलिङ्गः। अनन्तरम् एवमेव अन्ये ग्रन्थेषुपि विष्णुधर्मोत्तरपुराणे तत्र पुल्लिङ्गप्रयोगोऽपि दृश्यते। अपि तु तत्र कश्चन सन्देहो अस्ति। ब्राह्मणः इत्यपि शब्दः प्रयुक्तोऽस्ति विष्णुधर्मोत्तरपुराणे। मन्त्राः सब्राह्मणाः प्रोक्ताः, तदर्थं ब्राह्मणं स्मृतं। कल्पना च तथा कल्पाः, कल्पश्च ब्राह्मणस्तथा इत्यस्ति। अपि तु अत्रत्यम् अन्तिमं ब्राह्मणशब्दं, ब्राह्मणपदं सन्देहास्पदम् अस्ति। एतत् जातिवाचकत्वे अर्थः नान्वेति। ब्राह्मणशब्दः पुल्लिङ्गेपि उपयुक्तो वा यद्वा अयं पाठः दुष्टः इति सन्देग्धुम् अवकाशः अस्ति। कुत्रचित् पुल्लिङ्गेपि दृश्यते अयं शब्दः, अपि तु तत्र सन्देहो अस्ति। सः समीचीनः इति वक्तुं न शक्यते। यतः प्रायेण नपुंसक एव प्रयुक्तं, वेदेषु सर्वत्र नपुंसक एव प्रयुक्तमस्ति। अनन्तरं महाभारतेपि यैमे ब्राह्मणाः प्रोक्ताः मन्त्रा वै प्रोक्षणे गवाम् एते प्रमाणं भवता उताहो नेति वासव। अत्रापि ब्राह्मणशब्दः पुल्लिङ्गे प्रयुक्तः। केचन ईदृशान् प्रयोगान् आर्षान् मत्वा तान् न विचारयन्ति। कुत्रचित् पुराणेषु आर्षप्रयोगः इति कृत्वा यद्यपि पुल्लिङ्गे प्रयुक्तोऽस्ति, तत्तु अपि तु तस्य स्वाभाविकं लिङ्गं नपुंसकमेव। एवं तम् इतिहासश्च पुराणञ्च गाथाश्च नाराशंसेश्चानुव्यचलन् इति मन्त्रोऽपि विद्यते। इतिहास, पुराण, गाथा, नाराशंसी प्रभृतीनां संग्रहः ब्राह्मणग्रन्थेषु लभ्यते इत्यर्थः। एवं ब्राह्मणशब्दस्य अर्थः बहुधा बहुभिः विवृतो अस्ति। तत् किञ्चित् द्रष्टव्यम् अस्माभिः। संस्कृतग्रन्थकाराः, भाष्यकाराः, वार्तिककाराः, टीकाकाराश्च बहवः ब्राह्मणशब्दस्य अर्थं विभिन्नस्थलेषु विवृतवन्तः। तत्र सायणाचार्यः ऋग्वेदभाष्यभूमिकायाम् एवं वदति, मन्त्रस्य अविवक्षितार्थत्वे तु विनियोगबोधनाय ब्राह्मणवाक्यम् उपयुक्तम्। यथा इदानीं गायत्री मन्त्रः विद्यते। गायत्री मन्त्रस्य कुत्र प्रयोजनं स्यात् इति मन्त्रात् न ज्ञायते। अस्य मन्त्रस्य कुत्र प्रयोजनं भवेत्, किमर्थम् एषः मन्त्रः
पठितोऽस्ति इति पृष्टे साक्षात् ज्ञातुं न शक्यते। मन्त्रस्य अर्थं यदि पश्यामः तर्हि अस्माकं धियः सम्यक् सर्वदा प्रचोदयात् कश्चन सविता देवः इति दृश्यते। कुत्र किमर्थम् इति साक्षात् न ज्ञायते। तादृशस्थलेषु अस्मात् मन्त्रात् एतत् कार्यं कुरु इति यद् वदति तस्य ब्राह्मणवाक्यम् इति वदामः। विनियोगबोधकः यत्र विवक्षितार्थः साक्षात् न ज्ञायते, कुत्रचित् मन्त्रेष्वेव दृश्यते। यथा अश्वस्य अभिधानी आदानम् इति। अश्वः तर्हि कुत्रचित् नेतव्यः, तस्य अभिधानी नाम किञ्चित् भवति। इमाम गृह्णन् रशनामृतस्य इति मन्त्रः अस्ति। इमां रशनाम् अगृह्णन् इत्युक्ते कश्चन पशुरस्ति, तस्य अभिधानी विद्यते, तं गृहीत्वा कश्चन नयति इति मन्त्रादेव यत्र ज्ञायते। तत्र प्रायः ब्राह्मणस्य अपेक्षा नास्ति। अपि तु यत्र मन्त्राद् अस्माभिः एतत् ज्ञातुं न शक्यते तादृशस्थलेषु ब्राह्मणवाक्यानां प्रयोजनम् अस्ति। विनियोगबोधनाय ब्राह्मणवाक्यम् उपयुक्तम्। कस्यचित् मन्त्रस्य कस्मिन् कार्ये उपयोगः स्यात् इति ज्ञापयितुं तदेव कर्मचोदना ब्राह्मणवाक्यानि इति आपस्तम्भेन उक्तम्। कर्मसु विनियोगं चोदयन्ति, मन्त्राणां कर्मसु विनियोगं यानि वाक्यानि चोदयन्ति तानि ब्राह्मणानि इति सामान्यं लक्षणम्। वेदमन्त्रार्थम् अन्यदपि अस्य प्रयोजनमस्ति। वेदमन्त्रार्थान् स्पष्टं विवरीतुं तेषां विनियोगक्रमं च वचनसन्दर्भे ब्राह्मणवाक्यानि उपयुज्यन्ते। कुत्रचित् मन्त्रगतपदानाम् अर्थविवरणमपि ब्राह्मणवाक्येभ्यः क्रियते। मन्त्रे कश्चन शब्दः अस्पष्टार्थः अस्ति अस्माकं। तत्र एकः दृष्टान्तः अस्ति। उग्रं वचो अपावधीं त्वेषं वचो अपावधीम् इति कश्चन मन्त्रः दर्शपूर्णमासे श्रुतः अस्ति। अहं किञ्चित् अपनुदानि, मम किञ्चित् नेष्टम्, एतदहम् अपाकर्तुम् इच्छामि। तत्र अंशद्वयम् उक्तं, यत्तु अपहन्तव्यम् इति। किं तत् इत्युक्ते उग्रं वचः एकं पदमस्ति, त्वेषं वचः इति अन्यः शब्दः विद्यते। उग्रं वचः इति किमेतत्, त्वेषं वचः इति किमेतत् इति न ज्ञातुं शक्यते। वचः इत्युक्ते वाक्यम् इत्यर्थः, अपि तु वाक्यं कथम् अपहन्तुं शक्यम्? अतः तत्र सः अर्थः न युज्यते, तस्य अन्वये क्लेशः अस्ति। तादृशसन्दर्भेषु एकं ब्राह्मणवाक्यं वदति, उग्रं वचो अपावधीन् त्वेषं वचो अपावधीमित्याह अशनया पिपासे हवा उग्रं वचः इति ब्राह्मणवाक्यं वदति। क्षुत् पिपासा अनयोः उग्रं वचः इति संज्ञा भवति। उग्रं वचः इति उग्रं वाक् नास्ति। अशनया पिपासे हवा उग्रं वचः इति श्रुतिर्वक्ति चेत् तर्हि तादृश अस्पष्टार्थानां मन्त्रगतानां पदानां विवरणार्थं ब्राह्मणवाक्यानि अपेक्षितानि। एवमेव त्वेषं वचः इत्युक्ते येनश्च वैरहत्यञ्च त्वेषं वचः। पापं वीरस्य हत्या यदि केनचित् क्रियते तादृशं येनश्च वैरहत्यञ्च त्वेषं वचः इति श्रुतिरेव व्याख्याति। नो चेत् अस्माभिः तस्य पदस्य अर्थः एव ज्ञातुम् अशक्यम्। अतः प्रथमं प्रयोजनं विनियोगबोधनं, मन्त्राणां कुत्र प्रयोजनम् इति। द्वितीयं मन्त्रगत अस्पष्टानाम् अर्थानां पदानाम् अर्थविवरणम्, एतदपि ब्राह्मणेषु दृश्यते। एवं वेदमन्त्रार्थान् स्पष्टं विवरीतुं। तृतीयः ब्राह्मणशब्दस्य यदि व्याकरणरीत्या अस्माभिः विश्लेषणं क्रियते तर्हि ब्रह्मसम्बन्धी ब्राह्मणम् इति सामान्येन अर्थः। ब्रह्मशब्दस्य अर्थः कः इत्युक्ते वेदोपि ब्रह्मशब्दस्य अर्थः। तर्हि वेदसम्बन्धी मन्त्रः इत्यर्थो भवति। ब्रह्म वै मन्त्रः, वेदो ब्रह्म इत्यादि श्रुतिवाक्यानि सन्ति। तथा ब्रह्मणां वेदानाम् इमानि व्याख्यानानि ब्राह्मणानि इत्यपि मन्त्राणां व्याख्यानरूपत्वं ब्राह्मणानां भवति इति वचनानुसारेण वेदमन्त्राणां व्याख्यानरूपवचनानां ब्राह्मणानि इति नाम इति बोध्यते। ब्राह्मणशब्दस्य अन्योपि अर्थः अस्ति, यज्ञक्रिया इत्यपि व्याख्यानं क्रियते। विनियोगः प्रायेण यज्ञेषु भवति। अतः किमस्ति ब्राह्मणानां यज्ञक्रियायां विनियोगः यज्ञसम्बन्धिकर्मणां विवरणात् तदवसरे तत्सम्बन्धिव्याख्यानस्य ब्राह्मणम् इति व्यवहारः अस्ति।
अत्र प्रायेण अस्माभिः तदेव दृश्यते। ऐतरेय ब्राह्मणे मन्त्राणां बहूनां विनियोगः प्रदर्श्यते, तदर्थम् आख्यायिकादिकम् उच्यते। तेनैव साकं मन्त्राणां विवरणमपि क्रियते। एवं रूपेण यज्ञसम्बन्धि मन्त्रार्थ विवरणं ब्राह्मणम् इत्यपि संजायते। अतः अत्र केचन काञ्चन दृष्टान्तानि दृष्टान्तः केचन प्रदर्शिताः। यथा दूरोहणं रोहति तस्य उक्तं ब्राह्मणम् इति ऐतरेय ब्राह्मणे आगच्छति। अस्य दूरोहण ब्राह्मणस्य व्याख्यानम् इत्थं। दूरोहणम् इति शब्दः प्रयुक्तः मन्त्रे। तर्हि दूरोहणं रोहति, स्वर्गो वै लोको दूरोहणं यत्तु आरोढुं न शक्यते तत्तु दूरोहणं, रोहणं कर्तुं क्लिष्टम् इति यत्र अस्ति तत्र दूरोहणम् इति शब्दः श्रुतौ प्रयुक्तः। अपि तु किं नाम दूरोहणम् इति सन्देहे स्वर्गो वै लोको दूरोहणम् इतारभ्य कश्चित् आरुह्य यदि गन्तुम् इच्छति स्वर्गं तत्तु तथा न शक्यते। तर्हि तस्य स्वर्गलोकस्य दूरोहणं, स्वर्गमेव तं लोकं रोहति य एवं वेद इति वदति। तर्हि यदेव दूरोहणम् असौ वै दूरोहो योऽसौ तपति, तर्हि सूर्य एव तत्र अस्माकं मार्गं दर्शयति, सोऽपि दूरोहः। सूर्यमण्डलोऽपि गन्तुं न शक्यते, सूर्यमण्डलात् तस्य आलम्बनेन स्वर्गलोकः गन्तव्यो भवति। कश्चिद्वा अत्र गच्छति, स यद्दूरोहणं रोहति एतमेव तद्रोहति। तत्र कथं रोहति, तस्य कश्चन मन्त्रः उपयुज्यते। हंसवत्या रोहति, हंसवत्या ऋचा आरोहति। तस्य कोऽर्थः इत्युक्ते हंस इति शब्दः यस्मिन् मन्त्रे भवति सा ऋक् हंसवती भवति। हगंसस्य चिषत् वसुरन्तरिक्षसत् होता वेदिषत् अतिथिर्दुरोणसत् दृषद्वरसत् तसद्यो मसदब्जा गोजार तजा त्रिजा ऋतं बृहत् इति मन्त्रः अस्ति। तस्य मन्त्रस्य हंसः इति प्रारम्भात् हंसवती ऋक् इति नाम। हंसवत्या ऋचा, हंसशब्दः तत्र सूर्यं द्योतयति, आकाशे हंसपक्षीव सञ्चरति इत्यर्थे हंसशब्दः सूर्यं द्योतयति। तर्हि विना श्रुतेः विवरणम् अस्माभिः ज्ञातुमेव न शक्यते। अतः दूरोहणशब्दं गृहीत्वा दूरोहणस्य स्थानविशेषवाचित्वं, तत्स्थानगमनसाधनः, साधनं किञ्चित् वक्तव्यं, तदर्थं कश्चन मन्त्रः वक्तव्यः। एतत् सर्वं मिलित्वा तत्र किमस्ति, एकं विनियोगं प्रदर्शितं भवति। अपि तु तेनैव साकं मन्त्रगतार्थानां तत्र कथम् अन्वयः सम्बन्धः इत्यपि ज्ञाप्यते। एवमेव गौरवीतं तस्योक्तं ब्राह्मणम् इत्यपि विद्यते। गौरवीतं षोडशी साम कुर्वीत, तेजस्कामः ब्रह्मवर्चसकामः, तेजो वै ब्रह्मवर्चसं गौरवीतं, तेजस्वी ब्रह्मवर्चसी भवति एवं विद्वान् गौरवीतं षोडशी साम कुरुते, नानदं षोडशी साम कर्तव्यम् इत्याहुः। तत्र सामसु कानिचन सामानि गातव्यानि भवन्ति कस्मिंश्चित् कार्ये। तत्र कश्चन ऋषिः गौरवीतः इति, तेन दृष्टं साम गातव्यं, गौरवीतकं साम भवति इति यजुर्वेदेऽपि प्रदर्श्यते। तादृश अस्मिन् गौरवीति ब्राह्मणे गौरवीति शब्दव्याख्यानम् अस्ति। एवं रूपेण ब्राह्मणेषु अस्माकं मन्त्रगतविषयाणां विवरणं लभ्यते, अन्यच्च विनियोगादिकं बोध्यते। एवं ब्राह्मणस्य प्रयोजनं, ब्राह्मणभागस्य वेदगत ब्राह्मणभागस्य प्रयोजनम् एवं ज्ञातव्यम्। एवमेव औदुम्बरी शब्दः ब्राह्मणम् अस्ति। अथ अस्मै औदुम्बरीम् आसन्दीं सम्भरन्ति, तस्याः उक्तं ब्राह्मणम्। अस्य व्याख्यानम् एवमस्ति। औदुम्बरीं समन्वारभन्त इषमूर्जम् अन्वारभे इति, ऊर्ध्वा अन्नाद्यम् उदुम्बरः, यद्वै तद्देवाः इषमूर्जं व्यभजन्त तत उदुम्बरः, उदुम्बरः समभवत्, तस्मात् सः 3 संवत्सरस्य पच्यते इत्यादि। उदुम्बर शब्दः प्रयोक्तव्यः। औदुम्बरं नाम कश्चन वनस्पतिविशेषः, वृक्षविशेषः, तस्य बलवर्धकत्वं तत्र वेदेषु उच्यते। इषम् ऊर्जम्, इट् नाम अन्नम्, ऊर्क् नाम बलम्। अन्नं बलं च यद्वर्धयति तादृशशक्तिः कस्मिंश्चित् वृक्षे अस्ति। अतः तस्मात् वृक्षात् बर्हिः आनेतव्यः, समिदादिकम् आनेतव्यम् इत्युच्यते। तदर्थं देवाः इषम् ऊर्जं व्यभजन्त, ततः उदुम्बरः समभवत्, तस्मात् सः प्रयोक्तव्यः इति।
अतः यज्ञगत हविषां विषये वा भवतु संभाराणां विषये वा भवतु तादृशमपि ब्राह्मणवाक्येषु दृश्यते। अस्मात् ब्राह्मणप्रवक्तारः ऋषयः एतान् शब्दार्थान् ब्रह्मणः व्याख्यानानि अमन्यन्त तस्मात् ईदृशानि व्याख्यानानि ब्राह्मणानि इति व्यवहृतवन्तः। तत्र श्रौतसूत्रेषु गृह्यसूत्रेषु सुलभसूत्रे धर्मसूत्रे इत्यादिषु निरुक्ते निदानग्रन्थे ब्राह्मणग्रन्थस्य वचनानि प्रमाणत्वेन उदाह्रियते। उदाहरणसमये इति विज्ञायते अथवा इतिह विज्ञायते इति ज्ञाप्यते। तत्र आपस्तम्भः वदति अन्त्येष्टि समये कस्यचित् माता वा पिता वा मृतः तत्समये तेन अन्त्येष्टिः इति संस्कारः कश्चन करणीयः, दहनसंस्कारः करणीयः। तत् दहनसंस्कारकृते मन्त्राः सन्ति। तेषां मन्त्राणां विवरणसमये श्रुतिर्वदति अग्नेः सर्वभुक् इति नामास्ति। अग्नौ यद्यत् प्रक्षिप्यते तत्सर्वं भस्मीकरोति अग्निः। यद्यपि सर्वं भुङ्क्ते अग्निः तस्य पुरुषाहुतिर्ह्यस्य प्रियतमा इति विज्ञायते इति आपस्तम्भसूत्रे लिखितम्। आपस्तम्भपितृमेधसूत्रे एवमस्ति। अग्नौ यद्यत् आहुतित्वेन प्रक्षिप्यते तत्सर्वं तेन भक्ष्यते, तथापि तस्य इष्टं किम् इति पृष्टे प्रियतमा आहुतिः का इति पृष्टे पुरुषाहुतिर्हि अस्य प्रियतमा। यदा कश्चन म्रियते तस्य शरीरस्य दाहः यदा क्रियते तत्र पुरुष एव आहुतिः अग्निः। पुरुषाहुतिर्ह्यस्य प्रियतमा इति ब्राह्मणवाक्ये अस्ति। तत्र सूत्रकारः वदति आपस्तम्भः पुरुषाहुतिर्ह्यस्य प्रियतमा इति विज्ञायते। ब्राह्मणवाक्यात् एतत् ज्ञायते। अत एव दहनसंस्कारस्य प्राधान्यं तस्य वैशिष्ट्यं च। तेन किं भवति इत्युक्ते तत्र मन्त्रः वदति एषः अग्निः मृतं एनं पितृत्वं प्रापयति, पितृलोकं प्रापयति, तस्य पितृत्वं सञ्जायते। तर्हि आगामि सन्ततेः सः योगक्षेमं सम्यक् द्रक्ष्यति। एतदर्थम् अग्निः तस्मै उपकरोति तत्र मन्त्रः भवति। एतस्य इति विज्ञायते इत्युक्ते ब्राह्मणवाक्येषु अस्ति इत्यर्थः। एवं रूपेण दुर्गोपि निरुक्तटीकायाम् एवम् उक्तवान्। इति विज्ञायते इत्यस्य अर्थम् एवं ब्राह्मणेऽपि विचार्यमाणे ज्ञायते इत्यर्थः। एवं रूपेण तत्र ऋषिभिः सूत्रेष्वपि ब्राह्मणशब्दस्य श्रुत्यर्थविवरणत्वेन चिन्तयन्ति। अनन्तरं मीमांसायामपि अत्र एतदपि द्रष्टव्यं। मीमांसाविषये किमुक्तमस्ति तत्र आम् प्रश्न अस्ति. So the brahmanas that you said so far, the examples, they illustrate the Aitareya Upanishad in the previous slide, some verses, or like we have 10,550 or so riks, right? So do we have brahmanas for each one of them, or some of them where they clearly say, okay, this is the brahmana for this rik or this Upanishad? How does the grantha look like? येषां यज्ञे विनियोगोऽस्ति तेषां मन्त्राणां विवरणं ब्राह्मणे दृश्यते। ऐतरेय ब्राह्मणे तत्र किमस्ति? ऐतरेय ब्राह्मणे ऋग्वेदसंहितायां दृष्टमन्त्रेषु ये होत्रा उपयोक्तव्याः, होता तत्र ऋत्विक् भवति। ऋग्वेदीयः ऋत्विक् होता इत्युच्यते। होतुः कार्यं यज्ञे यद्यद् भवति होत्रा विनियोक्तव्यानि ब्राह्मणानि ऐतरेये दृश्यन्ते। एवमेव तैत्तिरीये अन्ये केचन दृश्यन्ते। एवं तत्र षड्विंश ब्राह्मणे सामवेदीयानां दृश्यते। प्रत्येकवेदस्य कश्चन ऋत्विक् अस्ति। यथा होता ऋग्वेदस्य, अध्वर्यो यजुर्वेदस्य, उद्गाता सामवेदस्य, सर्वैः ऋत्विग्भिः मिलित्वा वेदवाक्यानां विनियोगः भवति। तत्तद्वेदगत ब्राह्मणेषु तत्तत् ऋत्विजा कर्तव्य कार्यविषये विनियोगविषये अपि तु सर्वेषां मन्त्राणां न भवति। सर्वेषां सूक्तानां विनियोगः इति नास्ति। यत्र यत्र यज्ञे होतुः कार्यमस्ति तदेव उक्तं। स्तोत्रं शस्त्रम् इति द्वेधा अस्ति। यत्र स्तोत्रं वा शस्त्रं वा यदि भवद्भिः पट्टिका दृष्टा चेत् तत्र ऋषिछन्द देवता विनियोगविषये अस्माभिः पट्टिका दत्ता। तत्र विनियोगे यदि पश्यन्ति तर्हि एवमेव दृश्यते। तत्र विभिन्नशस्त्रेषु प्रयोगः अस्ति। आग्निमारुतशस्त्रे प्रयोगः इत्यादि, ऐन्द्रवायवे अभिप्लवे इत्यादि। तत्तद्यज्ञेषु होतुः यत्र कार्यं, होत्रा मन्त्राः शस्यन्ते, मन्त्राणां शंसने प्रयोजनम्।
अनन्तरं तत्र गत विनियोगेषु ये मन्त्राः तत्र शाखा संहितायाम् उक्ताः तेषां तद् ब्राह्मणे विनियोगः दृश्यते। अपि तु कुत्रचित् मिलित्वापि भवति। प्रथमः अंशः होत्रा क्रियते, अनन्तरम् अध्वर्युणा, अनन्तरम् उद्गात्रा इत्यपि भवति। अनेन प्रारभ्यते, अन्येन अनुवर्त्यते इत्यपि भवति। अपि तु एकस्मिन् कार्ये बहूनां प्रयोगः स्यात्। अपि तु सर्वेषाम् इति नास्ति, येषां याज्ञिकविनियोगोऽस्ति, याज्ञिकविनियोगवतां मन्त्राणां विवरणं ब्राह्मणे दृश्यते। अतः यथा सोमयागस्य विवरणम् अस्ति ऐतरेय ब्राह्मणे। सोमयागे ऋत्विक्कार्येषु होतृकार्यं किं किम् इति हौत्रविषयकः ऋग्वेदमन्त्रात् गृह्यन्ते, आध्वर्यविषयः यजुर्वेदात् गृह्यते, एवम् औद्गात्रविषयः सामवेदात् गृह्यते। सर्वैः ब्रह्म सर्ववेदेभ्यः गृहीत्वा यज्ञम् एकं कार्यं निर्वर्त्यते। तत्तस्य शाखानुसारं तत्तस्य कार्यविवरणं तेषु तेषु ब्राह्मणेषु दृश्यते। अपि तु सर्वं मिलित्वा अपेक्षितं। केनचित् प्रारब्धव्यम्, अस्य कार्यं मध्ये आगच्छति, अनन्तरम् अन्यस्य कार्यं भवति। अतः सर्वेषां सर्वज्ञानं किञ्चिदिव स्थूलतया अवश्यम् अपेक्षितं भवति। होतुः अपि अध्वर्युकार्यं ज्ञातव्यं, कदा अध्वर्युः मां प्रेषयति तत्समये अहम् एतत् कार्यं कुर्याम्। तत्र सर्वत्र प्रेष इति शब्दः भवति। प्रेषः इत्यस्ति, अध्वर्युरेव सर्वान् प्रेषयति। इदानीं भवान् एतत् कुरु, अन्यः एतत् अन्येन एतत् कर्तव्यं। तत् कोआर्डिनेशन् अध्वर्युणा क्रियते। अपि तु एतस्य प्रतीक्षा स्यात्, कदा मम कार्यम् आगमिष्यति, अनेन एतत् कृतं वा, अनन्तरं मम कार्यं भविष्यति, अहं कुर्याम्, अनन्तरम् अग्रिमः कार्यं करिष्यति इति। अतः तत् सर्वं मिलित्वैव यज्ञे विनियोगो अस्ति। अपि तु विभागोऽपि विद्यते, तत् शाखीयं तस्य ब्राह्मणे विवृतमस्ति। अतः अत्र मीमांसायाम् एवं विचारो भवति, न केवलं ऋग्वेदस्य कृते चतुर्णामपि वेदानां ब्राह्मणं नाम किम् इति तत्र विचारो भवति। तदपि ज्ञातव्यम् इत्यर्थं मया एतद् योजितं। यद्यपि ऋग्वेदः पठ्यते अस्माभिः इदानीं, सामान्येन ब्राह्मणत्वं किं रूपं तत्तु मीमांसायां विवृतमस्ति। नास्ति एतद् ब्राह्मणे इत्यत्र लक्षणं विद्यते अथवा नास्ति इयन्तो वेदभागः इति क्लुप्तेरभावतः। तत्र एकः प्रश्नः द्वितीयाध्याये प्रथमपादे कर्मभेदविषये द्वितीयाध्याये चिन्त्यते मीमांसायां। तत्र एवं विचारः पूर्वं भवति, एतद् ब्राह्मणान्येव पञ्च हवीगुंषि इति मन्त्रः पूर्वं प्रदर्शितः। अपि तु तेषु के मन्त्राः, तेषां कानि ब्राह्मणानि इति ज्ञातुं ब्राह्मणस्य किञ्चित् लक्षणम् अस्ति वा न वा इति प्रश्नः उत्थापितः। एतद् ब्राह्मणानि इत्यत्र नास्ति लक्षणं, यद्वा लक्षणं विद्यते नास्ति इति पूर्वपक्षः। इयन्तो वेदभागाः इति क्लुप्तेरभावतः वेदानां परिमितत्वं तु नास्ति, अनन्ताः वेदाः इत्युक्तं। तर्हि के तत्र मन्त्राः, कानि ब्राह्मणानि कथं ज्ञातव्यम् इति पूर्वपक्षी वदति। मन्त्रश्च ब्राह्मणं चेति द्वौ भागौ, तत्र मन्त्रब्राह्मणयोर्वेदनामधेयम् इति सूत्रमस्ति। तत्र मीमांसासूत्रे मन्त्रब्राह्मणयोर्वेदनामधेयम्, वेदः इत्युक्ते तत्र द्विधा विभागः कर्तुं शक्यते। मन्त्रः इत्येकः, अन्यः ब्राह्मणम् इति। मन्त्रब्राह्मणयोः मिलित्वा वेद इति नामधेयं भवति। अनन्तरं यः मन्त्रः तदतिरिक्तः ब्राह्मणम् इति, अन्यत् ब्राह्मणम् इत्येतत् भवेत् ब्राह्मणलक्षणम्। मन्त्राणां मध्ये तत्र तेषां मन्त्राणां मध्ये ऋक् यत्र अर्थवशेन पादव्यवस्था, अनन्तरं गीतिषु सामाख्या, शेषे यजुःशब्दः। तर्हि मन्त्रेषु त्रिप्रकारकाः मन्त्राः सन्ति वेदेषु। एकः ऋक् इत्युच्यते। ऋक् इत्युक्ते छन्दोबद्धं भवति, प्रतिपादं इयन्तः वर्णाः इति नियमो विद्यते। द्वितीयः तेषामेव गानं यदा क्रियते तस्य सामा इति नाम भवति। एतदुभयम् अतिरिच्य यत् अवशिष्यते तत् यजुः इत्युच्यते। तर्हि मन्त्राणां लक्षणम् उक्तं, मन्त्रादन्यद् यद्भवति तत्तु ब्राह्मणम्। अन्यद् ब्राह्मणम् इत्येतद् भवेत् ब्राह्मणलक्षणम् इत्युक्तम्। तत्र एवं विवृतमस्ति, एतद् ब्राह्मणान्येव पञ्च हवीगुंषि। तत्र ब्राह्मणस्य लक्षणं नास्ति। कुतः? वेदभागानां येत्ता अनवधारणेन ब्राह्मणभागेषु अन्यभागेषु लक्षणस्य अव्याप्ति अतिव्याप्त्योः निराकर्तुम् अशक्यत्वात् इति चेन्न भागद्वय अङ्गीकारेण मन्त्रव्यतिरिक्तो भागः ब्राह्मणम् इति लक्षणस्य निर्दोषत्वात्। एतदपि सायणस्यैव जैमिनीय न्यायमाला इति सायणाचार्यैः मीमांसाविषये कश्चन ग्रन्थः लिखितोऽस्ति।
श्लोकरूपेण सर्वसूत्र सर्व अधिकरणस्य विवरणम् उक्त्वा अनन्तरं स्वेनैव व्याख्यापि कृता विद्यते तत्र एवं दृष्टम् अतः मीमांसा विचारेपि ब्राह्मणानां विषये लक्षणमस्ति वा इति पूर्वं पृष्टम् अनन्तरं तैरेव एतदुच्यते सर्वेषां वेदाध्ययनस्य एकं प्रयोजनं यदि कश्चन यज्ञं करोति वा न वा अपि तु प्रतिदिनं ब्रह्मयज्ञे प्रयोगस्तु सर्वेषां विद्यते तर्हि ब्रह्मयज्ञे श्रुतिः एवं वदति ब्रह्मयज्ञप्रकरणे मन्त्रब्राह्मणव्यतिरिक्ताः इतिहासादयोऽपि भागाः आम्नायन्ते श्रुतौ एतत् तैत्तिरीय आरण्यके अस्ति यद्ब्राह्मणानीतिहासान् पुराणानि कल्पान् गाथानाराशगुंसीः इत्युक्तमस्ति तत्र तर्हि मन्त्रब्राह्मण इति भागद्वयमेव भवद्भिरुक्तं मीमांसायाम् अपि तु वेदे एवं दृश्यते ब्राह्मणानि इतिहासान् पुराणानि कल्पान् गाथाः नाराशगुंसीः इति षोडः विभागः श्रूयते तर्हि कथं भागद्वयमेव इति भवद्भिरुच्यते इति पृष्ट्वा मैवं विप्रपरिव्राजकन्यायेन ब्राह्मणादि अवान्तरभेदानामेव इतिहासादीनां पृथगभिधानात् इति तत्र ब्राह्मणे अवान्तरविभागाः बहवः सन्ति अवान्तरविभागानां तत्र इतिहासाः पुराणानि गाथाः नाराशंस्या इत्यादयः ब्राह्मणेष्वेव अन्तर्भवन्ति अपि तु तेषां विभिन्नप्रकारकत्वं तत्र दृष्टान्तः एवं दृश्यते देवासुराः संयत्तासन् इत्यादयः इतिहासाः वेदेष्वपि मन्त्रविवरणार्थम् आख्यायिकाः भवेयुः वृत्तान्ताः भवेयुः तेषाम् इतिहासाः इति नाम भवति इतिहासो नाम रामायणमहाभारतादयो नास्ति वेदेष्वेव ब्राह्मणवाक्येषु यत्र उपाख्यानानि उच्यन्ते तेषाम् इतिहासाः इति नाम अस्ति यथा देवासुराः संयुक्ताः आसन् इत्यस्ति इन्द्रो वृत्राय वज्रमुदयच्छत् इत्यादि अस्ति इन्द्रः वृत्रेण युद्धं कृतवान् इत्यादि एवं प्रजापतिः प्रजा सृजत इत्यादि भवति यत्र वेदेष्वेव इतिहासाः भवन्ति तेऽपि ब्राह्मणे अन्तर्भवन्ति अतः एतत्तु पोषकं भवति पुष्टीकरोति मन्त्रार्थविवरणं किञ्चित् वक्तुम् उपाख्यानरूपेण यद्युच्यते तर्हि मनसि सम्यक् ध्रियते इति कृत्वा तत्र इतिहासाः भवन्ति अपि तु एते ब्राह्मणानाम् अवान्तरभेदा एव अनन्तरम् अस्माभिः दृष्टं यथा नासदासीन् नोसदासीत् इति सूक्तं दृष्टम् अस्माभिः मन्त्रे अस्यैव ब्राह्मणे तैत्तिरीयब्राह्मणे इदं वाग्रे नैव किञ्चनासीत् न द्यौरासीत् न पृथिवी नान्तरिक्षम् इत्यादि उच्यते एतत्तु पुराणम् इत्युच्यते इत्यादिकं जगतः प्रागवस्थाम् उपक्रम्य जगतः प्रलयावस्थादारभ्य सर्गप्रतिपादकं सृष्टिप्रतिपादकं वाक्यजातं पुराणम् इत्युच्यते अतः इतिहासाः पुराणानि एतदपि वेदभागाः एव भवन्ति अनन्तरं कल्पः इत्युक्तः पुराणानि कल्पान् गाथा कल्पः आरुणकेतुकचयनप्रकरणे समाम्नायते इति मन्त्राः कल्पोत ऊर्ध्वं यदि बलिगं हरेत् हिरण्यनाभे तदेको कुबेरायायं बलिः इत्यादि कुबेरादीनां कृते बलिः दातव्यः तद्विषयः कल्पः इति श्रुतावेव उक्तोऽस्ति एवं गाथाः इत्युक्तं किल तदपि अग्निचयने केषाञ्चन गाथाः भवन्ति यमगाथाभिः परिगायते यमादेवैन दुरन्ते इत्यादि उक्तमस्ति अतः मन्त्रविशेषाः गाथाः इत्युच्यन्ते एवं नाराशंस्यः इति मन्त्रे नाराशगुंसीः इत्युक्तमस्ति मनुष्यवृत्तान्तप्रतिपादिकाः ऋचः नाराशंस्यः तत्र एकस्मिन् यज्ञे पृच्छ्यते वसिष्ठगोत्रीयः कश्चन सात्यहव्यः इत्यासीत् सः अन्यं वसिष्ठगोत्रीयमेव देवभागः इति नामानम् अनयोर्मध्ये कश्चन विचारः प्रवृत्तः उभावपि यज्ञे पुरोहितौ एकः अन्यं पृच्छति वासिष्ठोः सात्यहव्यः देवभागं पप्रच्छ इति तयोर्मध्ये विचारः भवति सृञ्जय नाम कश्चन देशः विद्यते सृञ्जयानां तत् तेषां राज्ञां तद्देशीयराज्ञां कृते एषः पुरोहितः अस्ति हे सात्यहव्य त्वं सृञ्जयानां पुरोहितोऽसि सृञ्जयाः यदा यज्ञम् अनुष्ठितवन्तः भवान् तेषां कृते यज्ञं कथं निरूढवान्
कुत्र यज्ञं समापितं त्वया इति अनेन पृच्छ्यते इति श्रुतिर्वक्ति तत्र वासिष्ठः सात्यः व्योदेव भागं पप्रच्छ यत्सृञ्जयान् बहुयाजिनो यजो यज्ञे यज्ञं प्रत्यतिष्ठिपा यज्ञपताविति इत्युच्यते तत्र द्वयोः मध्ये विचारादिकं यथा तद्दिने पूर्वं मया उक्तं नृमेधः परुच्छेपः इत्युभावास्तां ते कस्मिंश्चित् आर्द्रे दारौ अग्निं जनयावः इति विचारं कृतवन्तः तत्र मनुष्याणां मनुष्यवृत्तान्तप्रतिपादिकाः ऋचः नाराशंस्यः तस्मात् मन्त्रब्राह्मणव्यतिरिक्तभागाभावात् लक्षणं सुस्थितं द्वयमेव विद्यते मन्त्रो वास्तु ब्राह्मणं वास्तु ब्राह्मणे अवान्तरविभागस्तु भवति तच्च ब्राह्मणं द्विविधं विधिरूपम् अर्थवादरूपं वा यत्पन्नशाखया वत्सानपाकरोति इति तावत् अनेन मन्त्रेण किञ्चित् कार्यं विधीयते तत्तु विधिरूपः इत्युच्यते तृतीयस्यामितो दिवि सोम आसीत् इति एतत् उपाख्यानरूपेण अस्ति सोमः दिवि तृतीयस्यां लोके आसीत् तस्मात् गायत्री छन्दः तद् तम् आहृतवती इत्यादि उच्यते सः अर्थवादः इत्युच्यते विधिर्वा भवतु अर्थवादो वा भवतु इतिहासो वा पुराणो वा गाथा वा नाराशम् अनेक प्रकारेण ब्राह्मण वाक्यानि दृश्यन्ते तत्तु एवं किञ्चित् अस्माभिः सम्यक् मनसि निधानार्थम् एवं ग्रहीतुं शक्यते ब्राह्मणानि इतिहासान् पुराणानि कल्पान् गाथाः नाराशंस्या इत्युक्ते ब्राह्मण विधाः ब्राह्मणवाक्यविधाः एवं भवन्ति इति ज्ञातुं शक्यं तच्च द्विविधं विधिर्वा भवतु अर्थवादो वा भवतु एवं रूपेण क्रमशः अस्माभिः ज्ञातव्यं भवति एकरूपं न भवति ब्राह्मणम् इति ब्राह्मणे बहु प्रकाराः सन्ति इति ज्ञातव्यं बहु प्रयोजनार्थम् एकैकस्य प्रयोजनार्थम् एकैकप्रकारकः ब्राह्मणवाक्यविशेषः अस्माकं दृश्यते यद्यपि ब्राह्मणं नाम वेदमन्त्राणां यज्ञपरव्याख्यानरूपः ब्राह्मणशब्दवाच्य अक्षरराशिः अनार्षः अस्ति इति हेतोः न ऋषि तत्र केषाञ्चन मतं ब्राह्मणानि पौरुषेयान्येव न अपौरुषेयानि इति केषाञ्चन वादः अस्ति पाश्चात्याः सर्वे एवं वदन्ति केवलं संहितानामेव अपौरुषेयत्वं ब्राह्मणानि तावत् तस्य विवरणमस्ति केनचित् ऋषिणा कृतम् अपि तु एतद् अपौरुषेयं न भवति इति वादोऽपि विद्यते तर्हि ब्राह्मणान्यपि अपौरुषेयाणि इति कथं ज्ञायते इति अत्र विवृतम् अतः पूर्वं मन्त्रः पूर्वं स्यात् अनन्तरं तस्य विनियोगः अन्यच्च कश्चन संवादः क्रियते इत्युक्ते तत्तु अर्वाकालीनं स्यात् तर्हि तत्कथम् अपौरुषेयं भविष्यति इत्यादि तेषाम् आक्षेपः अतः ब्राह्मणं नाम वेदमन्त्राणां व्याख्यानरूपः न तु साक्षात् वेदः अतः अनार्षः वेदस्य आर्षत्वम् अपौरुषेयत्वम् अभ्युपगम्यते अपि तु ब्राह्मणानां न अङ्गीकुर्मः इति केचन वदन्ति तर्हि ऋषिदृष्टेषु वेदेषु अन्तर्भवितुम् अर्हति न ऋषिदृष्टेषु वेदेषु अन्तर्भवितुम् अर्हति इति केचन मन्यन्ते एते तावत् अपौरुषेयाः न भवन्ति इति केषाञ्चन तथापि मन्त्रब्राह्मणयोर्वेदनामधेयम् अथवा आम्नायः पुनः मन्त्राश्च ब्राह्मणानि च इत्यादि कल्पसूत्रेषु दृश्यते अतः वयं तावत् पारम्परिके तत्र ट्रेडिशनल् व्यू एवं भवति परम्परागतं मतम् आधृत्य ब्राह्मणग्रन्थानां वेदत्वप्रतिपत्तौ कामपि प्रतिवायप्रसक्तिं न मनागपि पश्यामः ब्राह्मणानामपि अपौरुषेयत्वमस्ति संहितायाः यावत् अपौरुषेयत्वं तावदेव ब्राह्मणानामपि तत्र न कोऽपि भेदः एतदपि ज्ञातव्यं केचन एवं लिखन्ति तत्र हाग् पुस्तकमध्ये एवं सः लिखति the explanation for the mantra seen by a rishi is given by Ashwayana or given by the Sutrakara. That is what he says. Tatha nasti. Brahmana vakyanapi apaurushayatvam asti iti manasi nidheyam ityartha. Anantaram tatra Vedanga Jyotishepi etad drishyate. Lagadha nama Vedanga Jyotishasya Sutrakara. Sopi Vedahi yajnatham abhipravartaha ityuktavan. Tatra yajnasya mantra brahmane pramanam. Ubhayopi pramanam. तथा च सूचितं भगवता आपस्तंभेन मंत्र ब्राह्मणे यज्ञस्य प्रमाणं यज्ञस्य प्रमाणत्वादपि ब्राह्मणानि वेदाः इत्यवगम्यते वेदस्य प्रमाणत्वम् अस्ति ब्राह्मणस्यापि प्रमाणत्वम् उक्तं चेत् तस्यापि वेदत्वं भवति अतः ब्राह्मणान्यपि वेदा एव एतदर्थम् एवं प्रमाण प्रदर्शनम् अपेक्षितम्
एवं अथर्ववेदे गोपसब्राह्मणम् इत्यस्ति। गोपसब्राह्मणेऽपि गोपसञ्चापि पूर्वार्धे एवमिमे सर्वे वेदा निर्मिताः सकल्पाः सरहस्याः सब्राह्मणाः सोपनिषत्काः सेतिहासाः सपुराणाः। श्रुतावेव ब्राह्मणेषु इतिहास पुराण कल्प नाराशंस्यादीनाम् अन्तर्विभागस्तु भवति, अपि तु सर्वेषां वेदत्वं न आक्षेप्तव्यम्। तत्र वेदत्वं सर्वेषां ब्राह्मणप्रकाराणां सिद्ध्यति। यद्यपि किञ्चित् पूर्वं सञ्जातम् इति कथारूपेण भवति, तस्यापि अपौरुषेयत्वम् अस्ति, नित्यत्वम् अस्ति इति अस्मात्। अतः अत्र यजुर्वेदः प्रदर्शितः, ऋग्वेदः प्रदर्शितः, सामवेदः, एवं सर्वेषु वेदेषु सूत्रकाराः एवमेव अभिमन्यन्ते। अतः मन्त्राणां चातुर्विध्यं पुनः कात्यायनः निर्दिदेश। शुक्लयजुर्वेदे कात्यायनेन उक्तं ऋचो यजूंषि सामानि निगदाः मन्त्राः इति कात्यायनश्रौते दृश्यते। रक्षणार्थ तेषां ऋक् यत्र अर्थवशेन पादव्यवस्था गीतिषु सामाख्या शेषे यजुःशब्दः एतत्तु जैमिनीयसूक्तं मीमांसासूत्रे दृश्यते। एवम् आपस्तम्भः पुनः प्रवर ऊह नामधेयग्रहणानां रथ दुन्दुभिशब्दानां च अमन्त्रत्वं व्यवस्थापयति। तत्र केषाञ्चन शब्दानां साक्षात् श्रुतित्वं न भवति। तत्र श्रुतिः एवं करोति, यथा इदानीम् उपनयन प्रकरणमस्ति। उपनयन प्रकरणे आचार्यः शिष्यं बोधयेत्, गायत्रीम् उपदिशेत् इत्यस्ति। तत्समये शिष्यः मानवकः आचार्यं नमस्कुर्यात्, नमस्कृत्य तं प्रार्थयेत्, सावित्रीं भो अनुब्रूहि इति सः प्रार्थयेत् आचार्यं। तर्हि आचार्यः तस्मै उपदिशति, तत्सवितुर्वरेण्यमित्येषा इति तत्र श्रुतिरेव वदति। इमं मन्त्रं सः शिष्याय उपदिशेत् इति। तत्र यदा शिष्यः प्रार्थयते तत्समये तेन नमस्कारः करणीयः, अभिवादनं करणीयं। तर्हि अभिवादनसमये स्वस्य नाम वक्तव्यं। तन्नाम श्रौतं न भवति, नाम तावत् लौकिकं भवति। पित्रादिभिः नामकरणसमये यन्नाम कृतं तत्तेन प्रयुज्यते। यथा कस्यचित् दोरस्वामी इति नाम अस्ति इति चिन्तयन्तु, दोरस्वामी शर्मा इति वदति चेत् दोरस्वामी शब्दः वेदः न भवति। यद्यपि वेदे उक्तम् अमुष्या अस्मै आमुष्यायणाय इति मन्त्रं वदति, तत्र मन्त्रे एवमस्ति, अस्य इति तस्य नाम तत् स्थाने वक्तव्यम्। अनन्तरम् आमुष्यायणाय इत्यत्र तस्य पितुर्नामापि वक्तव्यम्। अस्य पुत्रः यद्वा एतद् गोत्रीयः एवं नाम युक्तः इति वक्तव्यं। तदेव आपस्तम्भेन उक्तं प्रवरविषये। प्रवरो नाम गोत्रस्य आर्षेयस्य प्रतिपादनं करणीयम्। अहम् एतद् गोत्रीयः, मम प्रवरः येषां ऋषीणां नाम्ना भवति इति। तत्तु तावत् साक्षात् वेदे भवति इति अन्तर्भवति इति न वक्तुं शक्यते। यत्र अभिवादनं क्रियते तत्र प्रवरः भवति, ऊहः भवति। श्रुतौ नाम साक्षात् नोक्तम्, अस्य अस्मै इत्युक्तं। That is, there is a gap given. You have to fill up that with your name. That swanama vedatvam na bhajate. Yadyapi that slot is given in the Veda. Asya amushmai amushyayanaya asya putraha evam namakaha iti tattu tatra uhaniyam. Uhaha nama yojyate. Asmabhi yojyate. Tatta namanusaram yojyate. Tasya tu vedatvam na bhavati. Tan namnaha vedatvam na bhavati. Apitu तद विहाय यत्र कार्य एतत् प्रयुक्तं तत्तु श्रुतिरेव भवति। प्रवर ऊह नामधेय ग्रहणानां तत्र प्रवरे ऊहे नामधेय ग्रहणे च येषु स्थानेषु तत्र ऊहो नाम कुत्रचित् किं नक्षत्रे जातः इत्यपि उपयुज्य अस्मिन् नक्षत्रे जातः इत्यपि वक्तव्यम् इत्यस्ति। तत्तु ऊहेनैव भवति। कः कस्मिन् नक्षत्रे जातः इति कथं श्रुतौ वक्तुं शक्यते? अभी तो सर्वेषां 27 नक्षत्राणां कृते देवताः सर्वं श्रुतौ उक्ताः सन्ति। अतः एतद् देवताक नक्षत्रे जातः कश्चित् एवं नाम अस्य प्रवरः एवं विद्यते इति प्रवर ऊह नामधेयानि प्रयोक्तव्यानि। अपि तु तेषां श्रुतित्वं न भवति इति तद्विहाय यत्र अस्माभिः स्वीयं किञ्चित् योज्यते तदेव श्रुतिर्न भवति। अपि तु श्रुतावेव ब्राह्मणम् अस्ति चेत्
तत्तु साक्षात् मन्त्र वेदे अन्तर्भवत्येव इति सः नम्मे व्यवस्थां कृतवान्। अतः एतदपि ज्ञातव्यं। कश्चित् अनन्तरं वक्ष्यति ब्राह्मणानि वेदे न अन्तर्भवन्ति, ते तु आर्षेयाः भवन्ति पौरुषेयाः भवन्ति इत्युक्ते तन्नास्ति इति अस्माभिः सम्यक् ज्ञातव्यं। तत्र प्रमाणं किम् इति तदर्थम् एतत् प्रस्तूयते। अनन्तरं निगदानां मन्त्रत्वमपि एवं युगपत्कालान्वा निगदान् अत्र अग्रे गत्वा दशविधाः भवन्ति। तत्र बहुधा पञ्चधा ब्राह्मणानि इत्यस्ति, षोडश ब्राह्मणानि, अष्टधा ब्राह्मणानि, दशधा ब्राह्मणानि, विभिन्नग्रन्थेषु विभिन्न अन्तर्विभागाः ब्राह्मणानां कृतं दृश्यते। तत्र हेतुः, निर्वचनं, निन्दा, प्रशंसा, संशयः, विधिः, परक्रिया, पुराकल्पः, व्यवधारणकल्पना, उपमानं, दशैते तु विधयः ब्राह्मणस्य तु। दश प्रकाराः ब्राह्मणानि भवन्ति। एतत् स्यात् सर्ववेदेषु नित्यं हि विधिलक्षणं। सर्वेषु वेदेषु यदा पश्यामः सर्वब्राह्मणेषु मध्ये दश प्रकाराः अस्माभिः दृश्यते इत्याह। तत्र हेतुः एवमस्ति, प्रत्येकस्य दृष्टान्तः प्रदर्श्यते। शूर्पेण जुहोति इत्यस्ति। अत्र एवं मया किञ्चित् पट्टिकारूपेण कृतं, ज्ञातुं सौकर्याय भवति। एतत् तन्त्रवार्तिके दृश्यते। जैमिनीयसूत्रस्य मीमांसासूत्रस्य शाबरभाष्यम् इत्यस्ति। शाबरभाष्यस्य तन्त्रवार्तिकम् इति कुमारिलेन लिखितं। कुमारिलभट्टस्य तन्त्रवार्तिके शाबरभाष्योपरि जैमिनी मीमांसासूत्रेषु तत्र एतद् दृश्यते। द्वितीयाध्याय प्रथमपादे अष्टमसूत्रे एतदस्ति। अतः तत्रत्यम् एकत्रीक्रियते। हेतुः, निर्वचनं, निन्दा, प्रशंसा, संशयः, विधिः, परक्रिया, पुराकल्पः, व्यवधारणकल्पना, उपमानं, दशैते इत्युक्तम्। येषां दशानां ये ब्राह्मणेष्वपि भवन्ति मन्त्रेष्वपि भवन्ति। एतत् द्वितीयं कालं यद् दृश्यते एतद् दशप्रकारकं मन्त्रेष्वपि दृश्यते, ब्राह्मणेष्वपि भवति। अत्र शूर्पेण जुहोति इति कुत्रचित् उक्तं। कश्चन होमः शूर्पेण करणीयः। शूर्पो नाम पान् इति सामान्येन bamboo based a pan kind of thing in which, let us say, you keep rice etc. Shurpam iti okay bhashaya you do winnowing winnowing. What you use for winnowing, yes, that is called shurpa. Now shurpena juhoti, it is you don't use the darvi etc. for some homa. Shurpa itself has to be used. Shurpena juhoti kutaha ityukte there is a karanam dattam. तेन हि अन्नं क्रियते इति। अन्नस्य पचनार्थं यदि 10 जनाः सन्ति कुटुम्बे, सर्वेषां कृते यदा अन्नं पच्यते तत्तु मुष्टिना न गृह्यते, शूर्पे गृहीत्वा तद्वत् अधिकतया यत्र अन्नसमृद्धिरिष्यते तत्र शूर्पेणैव जुहोति। तत्र होमसाधनं शूर्पत्वेन यदा उक्तं तस्य हेतुरपि प्रदर्शिता। शूर्पेण जुहोति कुतः इत्युक्ते तेन हि अन्नं क्रियते, तत्तु हेतुवचनम् इति। सहेतुकं, हेतुना साकं यत्र विधिर्भवति तत्र हेतुः इत्येव। ब्राह्मणेषु एकः विभागः हेतुरिति। इन्दवो वा मुषन्तिः इति मन्त्रेपि दृश्यते एव। तत्र हि इत्यपि योजनीयम्। इन्दवो वा मुषन्तिः इत्यस्ति। तत्र सोमयागे सोमस्य सोमपानं विहितं। कुतः इत्युक्ते सर्वेषाम् इंदुः सोमः बहु प्रियः किल, सर्वे कामयन्ते सोमम्, अत एव सोमस्य पानम् अपेक्षितम्। सर्वे उशन्ति, वशकान्तौ इति धातुः, सर्वे इन्दुम् उशन्ति किल, अत एव सोमपानं विधीयते। तत्र हि इत्येतत् कारणद्योतकम्। हि इत्युक्ते कारणं, हेतुं द्योतयति। एवं मन्त्रेष्वपि हेतवः भवन्ति, ब्राह्मणेष्वपि भवति। एवं निर्वचनं, बहुधा निर्वचनं श्रुतौ दृश्यते। तद्दिने मया उक्तं ब्रह्म स्वयंभू अभ्यानर्षते तर्षयो भवन् तद् ऋषीणां ऋषित्वं। ऋषीणां ऋषित्वं कथं जातम् इत्युक्ते ब्रह्म वेदः साक्षात् तान् प्रति आगतवत्। स्वयंभू ब्रह्म यान् प्रति आगच्छते ते तावत् ऋषयः इति। तदपि निर्वचनं ऋषीणां ऋषित्वम्। अत्र अन्यः दृष्टान्तः दृश्यते। तदेनमधिनोत् तद्दध्नोदधित्वम्। तत्र काचित् आख्यायिका अस्ति वेदेषु। इंद्रः वृत्रं हत्वा आगतवान्। तर्हि वृत्रहननानन्तरं बहु श्रान्तः अभवत्, तस्य परिश्रमः अधिकः आसीत्।
तस्य पुनः चैतन्यलाभार्थं सः ब्रह्माणं पृष्टवान्, भोः मम प्राणापानौ नष्टाविव भाति, मम शक्तिरेव नास्ति, तर्हि मम कथञ्चित् पुनः चैतन्यं यथा स्यात् तथा कुरु इति। तर्हि ब्रह्मा गाः वदति, गाः प्रति सः वदति, यूयम् ओषधीः सर्वाः खादध्वम्, ओषधीः खात्वा तर्हि क्षीरं ददतु, तर्हि क्षीरेण अस्य शक्तिः वर्धिष्यते इति ब्रह्मा वदति। तर्हि तथा भवति। तर्हि गाः तृणादिकं चारयित्वा आगत्य क्षीरं ददति, तर्हि क्षीरं तस्मै दीयते इन्द्राय। इन्द्रः वदति, क्षीरेण मम तृप्तिर्न सम्यक् न सञ्जाता, अमुं श्रुतं कुरुध्वम् इति। It is, you boil it. Initially, simply the milk was given as milked out. Then he felt it is not giving me sufficient strength. Tari shrutam kurute te bravit shrutam kritam. तथापि यदि किंचिदिव उत्तमम् अस्ति, अपि तु संपूर्णतया तृप्तिर्न सञ्जाता, बलं सम्यक् न सञ्जातं, तर्हि किं करणीयम् इति। दधि कुरुते इत्यब्रवीत्। तर्हि दधि कुरुत इति ब्रह्मा अब्रवीत्। तर्हि दधि कृतम् आसीत्। दधि कथं भवति इत्युक्ते क्षीरस्य आतञ्चनेन इति। आतञ्चनं नाम तक्रादि योजनेन आतञ्चनम् इति भवति। तदर्थं काचित् औषधी अपि विद्यते। पूतीकं पर्णवल्कम् इति, यत् पूतीकैर्वा पर्णवल्कैर्वा तञ्च्यात् आतञ्चनम् अनेन कर्तुं शक्यं। तर्हि रुचिः अधिकतया भवति तत्र। तर्हि दधि सञ्जातं, दधि इन्द्राय दत्तमासीत्। तर्हि सः उक्तवान्, अहम् इदानीं पूर्ववत् बलं प्राप्तोऽस्मि, तदेनम् अधिनोत्। तर्हि दधि इति शब्दः कथं सञ्जातः इति पृष्टे, अधिनोत्, यदेनम् अधिनोत् तद् दध्नः दधित्वम्। तर्हि दिवि प्रीणने इति धातुरस्ति, तस्मात् धिनोति इति रूपं, प्रीणयति इत्यर्थः। यत् इन्द्रम् एतत् प्रीणितवत् तस्मात् अस्य दधि इति नाम सञ्जातम्। यत् एनम् अधिनोत्, यत् इन्द्रम् अधिनोत् प्रीणनं कृतवत् तस्मात् दध्नः दधित्वं, दधि इति नाम सञ्जातम्। एतत् निर्वचनम् इत्युच्यते। तर्हि शब्दस्य निर्वचनमेव। प्रति द्रव्यस्य विषये कश्चन शब्दः प्रयुज्यते चेत् तस्य कारणम् अस्ति, एवं सञ्जातं। तर्हि तादृश परशतं निर्वचनानि सन्ति। अत्र केनचित् एकं PhD एव कृतं। मया एकवारम् एतद्विषये उक्तमासीत् निरुक्तविषये। तर्हि तत् स्वीकृत्य केवलं तैत्तिरीयसंहितायां 300 निरुक्तानि सन्ति। निर्वचनासन् कृष्णयजुर्वेद कम्पेर्ड् वित् यास्कास् निरुक्त, एवम् एकं PhD कृतमस्ति। तावन्ति विवरणानि सन्ति। तर्हि श्रुतौ यत्किञ्चित् उच्यते तस्य विवरणम् अवश्यं भविष्यति। तद् अस्माभिः अन्विष्य ज्ञायते चेत् तत्तु ब्राह्मणस्य कार्यं। ब्राह्मणस्य कार्ये हेतुप्रदर्शनमेकं, निर्वचनप्रदर्शनमेकं। द्वितीयप्रकारः मोघमन्नं विन्दते अप्रचेताः इति मन्त्रेष्वपि विद्यते। तत्र अद्यते अत्ति च भूतानि तस्मादन्नं तदुच्यते। अत्र उदानिषु महीरिति तस्मादुदकमुच्यते। एतत् मन्त्रेषु विद्यमानं निर्वचनं। तत्र द्युलोकात् स्वर्गलोकात् भूमिं प्रति यदा गङ्गा आगतवती तत्समये उदानिषुः महीम् इति, महीं प्रति उपरिष्टात्तः आगतवत् तस्मात् उदकम् इत्युच्यते। उत् उत्तमात् स्थानात् भूमिं प्रति आगतवत् इत्यर्थे उदकम् इत्युच्यते। अतः उदकशब्दस्य निर्वचनम् उदानिषुर्महीः इति, तस्मात् उदकमुच्यते। अन्यत् तस्मात् वार्नाम वोहितं, वाह वारी इत्यपि नाम अस्ति, तस्य कृतेपि निर्वचनं प्रदर्श्यते। एवं अपामपि अपशब्दः कथं सञ्जातः, तस्य आपलव्याप्तौ इति धातुरस्ति, सर्वत्र व्याप्तत्वात्। यत्र कुत्रापि जलं निक्षिप्यते तत्रैव न तिष्ठति। तर्हि इट इज डिफिकल्ट टू मेक समथिंग वाटर प्रूफ, तथा अर्थः। सर्वत्र व्याप्नोति, तर्हि व्याप्नोति इत्यापः इत्येव। एवं रूपेण निर्वचनं यत् एतदपि ब्राह्मणवाक्येषु भवति। मन्त्रेषु पदानि भवन्ति, अपि तु पदानां विवरणं विभिन्नप्रकारेण ब्राह्मणवाक्यैः क्रियते। अतः तृतीयं निन्दा इत्यस्ति। कुत्रचित् किञ्चित् न करणीयम् इति वक्तुं, यत्र निषेधः भवति, निषिध्यमानस्य ज्ञानार्थं यदि निषिद्धं कश्चित् करोति सः निन्द्यते।
तर्हि निन्दा मास्तु इति निषेधात् कश्चन निवर्तते इत्यर्थः। तत्र बर्हिषि रजतं न देयम् इत्युक्तं। यज्ञेषु रजतं दक्षिणात्वेन न देयम्। तत्र हिरण्यं देयम् इति वक्तव्यं। हिरण्यं देयम् इति वक्तुं रजतं न देयम् इति श्रुतिर्वदति। तर्हि अस्य दानेन किं भविष्यति इति दोषः ज्ञायते। तर्हि रजतदानं न भविष्यति। बर्हिषि रजतं न देयम्। कुतः? सोरोदीत् यदरोदीत् तद्रुद्रस्य रुद्रत्वम्। अग्निः कदाचित् क्लेशेन रुदितवान्, यतः अरोदीत् तस्य रुद्रः इति नाम सञ्जातः। तत्र तस्य अश्रु यदासीत्, अश्रु यदा रुदितवान् अग्निः, तस्य चक्षुषः अश्रुबिन्दवः पतितः, ते एव रजतम् अभवत्। अश्रुजगं हि रजतम् अश्रुणः जातम्। अश्रुणः जातं रजतं यदि रजतं दीयते दक्षिणात्वेन अस्य गृहे रुदन्ति, पुरास्य संवत्सरात् गृहे रुदन्ति इति श्रुतिर्वदति। रोदनात् अश्रुजं रजतं, रजतं यदि कश्चित् दक्षिणात्वेन ददाति तस्य गृहे रोदनकारणं भविष्यति। अतः एतत् न देयम्। तर्हि न देयम् इत्युक्ते किं देयं भवन्? हिरण्यं देयम् इति वक्तुं हिरण्यापेक्षया अस्य न्यूनत्वम् अस्ति इति श्रुति। तत्र निन्दा इति वदामः। तत्र निन्दा निन्द्यं निन्दितुं न भवति, अपि तु निन्द्यादितरं प्रशंसितुं भवति। अत्र न हि निन्दा न्यायः इति अस्य नाम भवति। मीमांसायाम् एतद् विवृतं। तस्य न हि निन्दा न्यायः इति सामान्येन वदामः। न हि निन्दा इत्युक्ते निन्द्यादितरं प्रशंसितुं कस्यचित् निन्दा क्रियते। निन्दायाम् अभिप्रायो नास्ति, रजतनिन्दायाम् अभिप्रायो नास्ति, हिरण्यप्रशंसायाम् अभिप्रायः अस्ति। हिरण्यप्रशंसार्थं रजतनिन्दा क्रियते। रजतं मा भूत् हिरण्यमेव अस्तु इत्यर्थे एवम् अस्ति। एवम् अमेध्या वै माषाः इत्युच्यते कुत्रचित्। एवं बहुत्र एवम् अस्ति। यथा अपशवो वा अन्ये गो अश्वेभ्यः इति कुत्रचित् उच्यते। गो अश्वेभ्यः अन्ये ये पशवः भवन्ति ते अपशव एव। नाम यज्ञेषु तेषां विनियोगः अधिकतया नास्ति, तर्हि तेषां पशुत्वमेव, अपि तु पशुत्वं नास्ति इति नाभिप्रायः, यज्ञेन उपयोक्ष्यन्ते इत्यर्थः। प्रशस्तत्वं नास्ति। कस्यचित् प्रशंसां कर्तुम् अन्यस्य निन्दा अत्र एवं दृश्यते। एवमेव धान्येषु मध्ये अपि अजक्षीरेण किञ्चित् होमः विधीयते। अजक्षीरेण जुहोति इति विधीयते। अजस्य अजायाः क्षीरं यत्र विहितं तद्विहाय यदि धान्येन एतत् होमः क्रियते तर्हि दोषाय भवति इति तत्र उच्यते। जर्तिलः इति किञ्चित् धान्यम्, एवं गवीधुकम् इत्यन्यत् धान्यम्। एतत् अन्येषां होमानां कृते तस्मिन्नेव कार्ये प्रयुक्तम्। अपि तु प्रधानहोमस्य कृते अजक्षीरेण जुहोति इति विधेयं भवति। अस्य कार्यस्य कृते ते नोपयुक्ताः इति अनाहुतिर्वै जर्तिलाश्च गवीधुकाश्चेति। जर्तिलाः गवीधुकाश्च अनाहुतयो भवन्ति। अरे भोः, भवद्भिरेव अन्यस्मिन् कार्ये प्रयुक्तं, नाम तत्र समीचीनम्। एतत् फलस्य कृते एतत् कार्ये एतद् देवतायाः वा अनिष्टं, यद्वा एतत् फलस्य कृते वा अनिष्टं, तर्हि अत्र तन्मास्तु। अत्र अनाहुतिर्वै जर्तिलाश्च गवीधुकाश्च। किं करणीयम् इत्युक्ते अजक्षीरेण जुहोति। एतत् मनसि सम्यक् प्रतिष्ठार्थं किञ्चित् यत् क्रियते तत्र गौरवबुद्धिः स्यात्। एतदर्थम् एतदतिरिक्तं किञ्चित् निन्दा क्रियते इत्युक्ते किञ्चित् प्रशंसार्थम् एवम् अस्ति इति। एवं मन्त्रेषु अपि मोघमन्नं विन्दते अप्रचेताः। यज्ञे विनियोगं विना कश्चित् अन्नं भुङ्क्ते तर्हि साक्षात् पापमेव भुङ्क्ते। मोघम् अन्नं विन्दते, मोघं नाम व्यर्थम् इत्यर्थः। यः कश्चित् यज्ञे प्रयोगं विना स्वकारणाय स्वार्थाय किञ्चित् पचति। गीतायामपि उक्तमस्ति, यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः। यज्ञशिष्टस्य यज्ञशेषस्य भोजनेन सर्वकिल्बिषैः। अपि तु यदि ते तु अघं भुञ्जते पापाः ये पचन्ति आत्मकारणात् इति गीतायां। ये आत्मकारणात् पचन्ति ते तु अघं भुञ्जते पापाः भवन्ति। ते त्वघं भुञ्जते पापाः ये पचन्ति आत्मकारणात्। अतः भगवन् निवेदनं विना, निवेदितं विना यदि किञ्चित् स्वीक्रियते,
मोघमन्नं विन्दते अप्रचेताः इति श्रुतिः अन्नसूक्ते श्रुतौ एवमस्ति एवं निन्दा तावत् अन्यस्य प्रशंसार्थम् एतद् यज्ञशेषस्य प्रशंसार्थं यज्ञशिष्टमेव यज्ञो नाम देवपूजा देवपूजा उपयुक्तस्य प्रसादत्वेन यदा स्वीक्रियते तस्य प्रशंसा करणीया तर्हि तद्विहाय यः कश्चित् स्वार्थे किञ्चित् प्रयुङ्क्ते तत्तु निन्द्यते एवं निन्दापि भवति प्रशंसापि भवति यथा वायुर्वैक्षेपिष्ठा देवता वायुं देवतात्वेन स्वीकृत्य यदि यज्ञः क्रियते तर्हि धनं लभ्यते अपि तु धनं झटिति लभ्यते शीघ्रं लभ्यते कुतः वायुर्वै क्षेपिष्ठा देवता देवतासु मध्ये अत्यन्तं क्षिप्रं गच्छति वायुरेव अतः क्षेपिष्ठा इति तावत् सूपर्लेटिव् भवति यावता वेगेन वायुर्गच्छति तावत् शीघ्रम् अस्य धनं लभ्यते तत्तु प्रशंसार्थं देवतायाः प्रशंसार्थम् एवमेव यस्य पर्णमयी जुहोर्भवति न पापज्ञ श्लोकं शृणोति जुहु नाम सृक् स्रुव इत्यादि दर्वी स्थाने उपयुज्यमानः वनस्पतिरूपः तत्तु यदि पलाशमयः भवति तर्हि पर्णम् इति पलाशस्य नाम पलाशवृक्षस्य पर्णः इति नाम अस्ति पर्णमयी जुहुः भवति चेत् पर्णमयी जुहुः उपयुक्तं चेत् यागेषु तर्हि तस्य सत्कीर्तिः भवति न पापं श्लोकं शृणोति अस्य अपवादः लोके न श्रूयते पुण्यमेव श्लोकं शृणोति यस्य पर्णमयी जुहुः भवति न सः पापं श्लोकं शृणोति श्लोकः नाम कीर्तिः उक्तिः कश्चित् एनं प्रति न किमपि दुष्टं वदेत् सर्वे एनं प्रशंसेयुः कार्यस्य कृते यत्किमपि वनस्पतिः उपयोक्तुं शक्यते अपि तु पर्णस्य विधिः एतदर्थं क्रियते पर्णस्य सम्बन्धात् तत्र ब्रह्मवर्चसम् अस्ति गायत्र्याः पर्णेन सम्बन्धः अस्ति गायत्र्येव सोमवानयन समये पर्णः सञ्जातः इति श्रुतिर्वदति अतः पर्णमयी जुहुरुपयुक्तश्चेत् पर्णमय्याः जुह्वाः एतत् प्राधान्यम् अस्ति सः न पापं श्लोकं शृणोति एतत् प्रशंसार्थं तत् द्रव्यप्रशंसा देवता प्रशंसा कार्यप्रशंसा यथा अश्वमेधस्य विषये सर्वं पाप्मानं तरति तरति ब्रह्महत्यां यो अश्वमेधेन यजते अश्वमेधस्य प्रशंसा सर्वपापतरणशक्तिः ब्रह्महत्यातरणशक्तिरपि तस्मिन् कार्ये विद्यते अतः क्रियायाः प्रशंसा देवतायाः प्रशंसा द्रव्यस्य प्रशंसा इति बहुधा प्रशंसादिकमपि दृश्यते ब्राह्मणवाक्येषु अनन्तरं संशयोऽपि बहुत्र विचारः भवति होतव्यं दीक्षितस्य गृहाय न होतव्यमिति तत्र प्लुतोऽपि भवति गार्हपत्ये अग्नौ होमः करणीयो वा न वा होतव्यं गार्हपत्ये न होतव्यं वा इत्यादि विचारः किं कृते किं भविष्यति इति तत्र विचारोऽपि भवति अनेन एषः दोषः अन्यत्र अन्यः दोषः तर्हि तृतीयः मार्गः कुत्रचित् उच्यते एवं रूपेण विचारोऽपि विचार्य ज्ञानम् एतत् ब्राह्मणानां प्रयोजनम् इति ज्ञातम् एवमेव तद्व्यचिकित्सत् जुहवानी माहौषामिति तद्व्यचिकित्सत् ब्रह्मा प्रथमवारं तेन होमः करणीयः आसीत् अग्नौ होमं करवाणि वा न वा इति तस्य सन्देहः आसीत् व्यचिकित्सते विचिकित्सां कृतवान् सन्देहः आसीत् विचारितवान् इत्यर्थः अग्नौ जुहवानि होमं कुर्यां वा माहौषं वा न करणीयं वा इति चिन्तितं तेन अनन्तरं तस्य स्वैव वाग् अब्रवीत् तस्य अन्तस्थः जुहुधि इति किञ्चित् शब्दं तेन श्रुतं कः वदति जुहुधि इति सः पृच्छति स्वैव ते वागित्यब्रवीत् तर्हि स्वाहा इति शब्दं प्रयुङ्क्ते इति तत्र दृश्यते स्वाहाकारस्य विधानार्थं किञ्चित् विचारपूर्वकं किञ्चित् अस्माकं विषयं ब्राह्मणवाक्यं ज्ञापयति अतः ब्राह्मणवाक्यानाम् एतदपि तत्र संशय तस्य उच्छेदनम् उभयमपि संशयं क्रियते यथा एकादशी दिने कस्यचित् श्राद्धकार्यं करणीयम् अस्ति करणीयं वा न वा केचन एवं वदन्ति एकादश्यां न भोक्तव्यम् इत्यस्ति तर्हि तद्दिने यदि श्राद्धः करणीयः कश्चन ब्राह्मणः आगत्य तेन भुज्यते चेत् तस्य नियमस्य भङ्गः भविष्यति अतः एकादशी दिन श्राद्धं तद्दिने न करणीयम् इति केचन वदन्ति अन्ये वदन्ति यस्मिन् दिने मृतः पिता वा माता वा तद्दिनस्य अतिक्रमः न युक्तः तर्हि मृताहं समतिक्रम्य चण्डालः कोटिजन्मसु इत्युक्तम् अस्ति
मृतदिनं यदि कश्चित् अतिक्रमते तर्हि सः चण्डालो जायते इत्युक्तमस्ति। अनयोर्मध्ये किं करणीयं प्राश्यान्न प्राश्यामिति इति श्रुतिः तत्र वदति। तद्दिने प्राश्यं वा न वा तर्हि उभयत्रापि दोषो विद्यते। यत्र आश्नीयात् जन्यमन्नमद्यात् तर्हि तद्दिने यः अन्नं भुङ्क्ते केवलं पापमेव भुङ्क्ते इति श्रुतिरस्ति। जन्यमन्नमद्यात् यन्न आश्नीयात् तर्हि न भुङ्क्ते इति पितृभ्यः आवृश्येत पितॄणां शापः भविष्यति। तर्हि किं करणीयम् इति पृष्ट्वा अवघ्रेयमेव इति उत्तरं ददाति श्रुतिः। अन्नं तु परिवेषणीयं, भोक्तुः दोषो नास्ति। यः ब्राह्मणत्वेन भुङ्क्ते तस्य दोषो नास्ति, तस्य उपवासफलमेव भवति इति श्रुतिर्वदति। अपि तु कर्ता स्वयं न भुञ्जीत, अपि तु तर्हि तस्य शेषः अपेक्षितः, पितृशेषः अपेक्षितः। तर्हि अनेन अवघ्रातव्यम् इति श्रुतिर्वदति। यदि भवता तद्दिने उपवासनियमः अस्ति तर्हि भवान् न भुञ्जीतः, अपि तु अवघ्राणं करणीयम्। अवघ्रेयमेव तन्नेव प्राशितं नैवाप्राशितम्। एतत् प्राशितेपि अन्तर्भवति अप्राशितेपि अन्तर्भवति। साक्षात् न भुक्तं तस्य गन्धः स्वीकृतः इति कृत्वा भुक्तेपि अन्तर्भवति। तर्हि तादृश यत्र यत्र धर्मसन्देहः भवेत् तत्सर्वम् अस्माकं संशय तन्निरासपूर्वकं ब्राह्मणभागादेव ज्ञायते। अत एव ब्राह्मणान् अपेक्षितानि। एवं दशधा प्रकारे यः संशयः इति अत्रैव अस्माभिः दृष्टम्। अधस्विदासीत् उपरिस्विदासीत् इति दृष्टम्। एतदपि संशयरूपमेव अस्ति, मन्त्रे एव अस्ति। आसीद्वा न वा, कुत्र आसीत्, उपरि आसीत् वा, नीचैरासीत् वा, एतत् संशयरूपेण अनन्तरं किञ्चित् तेन बोध्यते। अतः संहितास्वपि दृश्यते। एतत् रैट् सैड् कालं मन्त्रेष्वपि एवं दशप्रकाराः दृश्यन्ते। लेफ्ट् सैड् तावत् ब्राह्मणानां विषये ब्राह्मणभागे यदस्ति। अतः केवलं ब्राह्मणेषु इति न, वेदेष्वेव दशप्रकाराः भवन्ति, मन्त्रेष्वपि कुत्रचित् एवं दृश्येत। गुरुवर्य, स्वाहा विषये यदुक्तं मया न अवगतं, पुनरेकवारं कृपया। एकवारं ब्रह्मा अग्निं स्रष्टुम् ऐच्छत्। अग्निः स्रष्टव्यः आसीत्। अग्निस्तावत् अनेन ध्यातः। अग्निः एवं स्यात् इति वेदमन्त्रेण अग्निः सृष्ट्यर्थं मन्त्रः प्रयुक्तः। तर्हि तस्य अन्तः अग्निरागतः। ब्रह्मणः शरीरान्तः अग्निः प्रविष्टः। तं बहिः आनेतुम् एषः ऐच्छत्। कथं सः आगच्छेत् इति। तर्हि तं वागभ्यवदज्जुहुधीति काचित् वाक् तेन श्रुता होमः करणीयः। तर्हि होमः करणीयः इत्युक्ते चिन्ता अभवत् अस्य। करणीयम्, अग्नौ तु करणीयम्, अग्निः बहिर्नास्ति, कथं मया क्रियेत इति तस्य चिन्ता अभवत्। तत् व्यचिकित्सते। विचिकित्सा नाम सन्देहः। यदि ते धर्मविचिकित्सा वा वृत्तिविचिकित्सा वा स्यात् इत्यादि उपनिषदि दृश्यते। विचिकित्सा नाम विचारः। तर्हि जुहवानि होमं कुर्यां वा मा हौषं वा, जुहवानी मा हौषाम् इति व्यचिकित्सते। तस्य चिन्ता एवम् आसीत्। तर्हि वाक्तु अभ्यवदत् जुहुधीति। तर्हि कः एतां वाचम् उक्तवान् इति, कस्त्वमसि इति ब्रह्मा पृच्छति। कस्त्वमसि, कः जुहुधि इति वदति। स्वैव ते वागित्यब्रवीत् इति तस्य उत्तरम् आगच्छति। स्वा वाक् एव, त्वदीया एव वाग् एतत् इति। तर्हि वाक् कुतः आगतम् इत्युक्ते अन्नमयं हि सौम्य मनः आपोमयः प्राणः तेजोमयी वाक् इति श्रुतिर्वदति। अन्तः यः अग्निः आसीत् स एव उक्तवान् जुहुधि इति। त्वं स्वाहा इति वद, अहं बहिरागमिष्यामि। तस्मादेव होमेषु सर्वत्र स्वाहा शब्दः प्रयुज्यते। तत्स्वाहाकारस्य जन्म इति श्रुतिर्वदति। स्वाहाकारयोजनं कदा प्रभृति आसीत् इति पृष्टे ब्रह्मा प्रथमतया यदा चिन्तितवान् तत्समये तस्य स्वान्तर्गत तेज एव वाग्रूपेण स्वाहा त्वं होमं कुरु इत्युक्तवत्। तर्हि बहिरागतः अग्निः तस्मिन् होमं कृतवान्। स्वाहा शब्दः ब्रह्मणा प्रथमं प्रयुक्तः। तत्समये तेजोरूपेण अन्तः यः आसीत् सः अनन्तरं बहिः दृश्यरूपेण अभवत्। तदनन्तरं लोके होमस्तु क्रियते।
विचारः एवं भवति, विचारात् किञ्चित् सञ्जायते, तद् विव्रियते ब्राह्मणवाक्येन। एतदर्थं दृष्टान्तत्वेन प्रदर्शितम्। So in that situation, is it because of swa aha, or is it swa ha as in juho ha to sacrifice? No. Aha, that is told. Oh, swa aha, su aha. Swa vak aha, swaivate vagitya bravit. Swa vak aha. His own sound told him. But that came from Agni, because Agni, even now, the production of sound is through the air column pushed by the fire inside our body. Atma buddha sametyartha mano namah kayagni mahanti sa prerayati marutam. Jataragnihi tasmade udanattvena vag bahiragacchati. Agnihi antah asit saha uktavan tad anusaranena homakrita tari bahi agnihi drishyate idanim. अग्नि सृष्टि एवं अभवत् अग्नौ स्वाहा शब्देन होमः करणीयः इति वक्तुं श्रुतिः एवं वदति एवं विधिस्तु सर्वत्र दृश्यते दशपूर्णमासाभ्यां स्वर्गकामो यजेत यजमानेन संहितोदुम्बरी भवति इत्यादयः विधेयः साक्षात् विधेय एवं वसन्ताय कपिञ्जला नालभते इत्यस्य एवं मन्त्रेषु अपि दृश्यते परक्रिया माषान् एव मह्यं पचन्ति परक्रिया अन्यः एवं कृतवान् इत्यादि इन्द्रोपि कदाचित् वृत्रवधानन्तरं बहुभ्यः कार्येभ्यः पुनः यथापूर्वं शक्तिं प्रतिष्ठां च लब्धवान् इत्युच्यते एकवारं तेन व्रीहिम् अग्नौ साक्षात् प्रक्षेप्तुम् इच्छा आसीत् अभी तो अग्नि निरुद्धवान् आमं वस्तु अग्नौ न प्रक्षेप्तव्यम् इति न मयि आमगं होष्यसीति तर्हि सः धानाः कृतवान् इति धानाः इत्युक्ते अवल् इत्युच्यते अवलक्की इति वदन्ति तस्य धानाः इति नाम व्रीहेः सङ्घट्टनात् तत्तु धानाः इति सञ्जायते धानाभिः होमः करणीयः तन् धानाभिरश्रीणात् इति श्रुतिर्वदति श्रुतं करणीयं तस्य लाजत्वम् इत्युच्यते यदि व्रीहिः भ्राष्ट्रे नाम जलं विना तस्य यदि दीपनं भवति तत्र तत् लाजत्वेन परिणमते लाजो वा भवति यद्वा धानाः वा भवति धानाः लाजाः इत्यादयः विधीयन्ते तत्समये आमत्वेन न प्रयोक्तव्यं साक्षात् धान्यम् आमं न प्रयोक्तव्यं तत्र किञ्चित् पक्वत्वम् अपेक्षितं कथञ्चित् तस्य पक्वत्वम् अपेक्षितम् इति कृत्वा पक्वमेव होमं कुर्यात् इति वक्तुं श्रुतिः एतत् तादृशस्थलेषु एवं दृश्यते परक्रिया इन्द्रेण तन् धानाभिरश्रीणात् हारियोजन होमः इति किञ्चिदस्ति सोमयागे हारियोजन विषये एवम् उच्यते हरिः इति इन्द्रस्य नाम अस्ति हरिः एतद् योजितवान् अतः हारियोजनम् इति नाम सञ्जातम् इत्युक्तं तत्समये तत्र द्रव्यत्वेन धानाः उपयुज्यते धानाः करम्बः परिवापः पुरोडाशः पयस्या तेन पङ्क्तिराः पञ्चधा होमान् कृत्वा पुनः यथा प्रकारं सा स्वप्रतिष्ठां लब्धवान् इति अतः सोमयागे एतत् करणीयम् इति श्रुतिः विदधाति अतः विधिषु एवं बहु प्रकारः अन्येन एवं कृतम् इति परक्रिया इत्युच्यते तत्र माषानेव मह्यं वचन्ति कुत्रचित् माषाः प्रयुक्ताः कुत्रचित् निषिद्धाः अमेध्या वै माषाः इति कुत्रचित् उच्यते कस्मिन् कार्ये किं प्रयोक्तव्यम् इति तु विभिन्नवाक्येभ्यः ज्ञातुं शक्यते तत्र सहस्रमयुता what is the point behind parakriya? So somebody else did it, somebody else is doing it, what somebody did to get some result, so using that as an analogy, if you want to get this result, do this. तत्र सम्पूर्ण प्रकरणम् एवम् अस्ति कश्चित् बबरः प्रावाहणिरकामयत वाचः प्रवदितः स्यामिति इति उच्यते कश्चित् प्रवाहणस्य पुत्रः बबरः आसीत् बबरः नाम मूकः तस्य वाक्शक्तिरेव नासीत् सः एवं चिन्तितवान् वाचः प्रवदितः स्याम् मया सम्यक् वाक् प्रवचनं कर्तुं वाक् भवेत् इति सः चिन्तितवान् सः किं कृतवान् इत्युक्ते पञ्चरात्रं सत्रं तेन कृतमासीत्
स एतं पञ्चरात्रम् वश्यते तमाहरते तेन यजत ततो वै स वाचः प्रवदिता अभवत् कश्चित् किञ्चित् कामयमानः किञ्चित् कार्यं कृतवान् अनेन कार्येण तत् कामना सम्पूर्णा अतः अन्येषां प्रतिपि उपदेशः एवं क्रियते भवान् अपि यदि एतं फलम् इच्छति तर्हि एतत् कार्यं कुरु इति तत् परक्रिया दृष्टान्तार्थम् उपयुज्यते तत् केनचित् परीक्षितम् एतत् सफलमस्ति तर्हि दृष्टान्ताय परक्रियाः उपयुज्यन्ते परक्रियाः मनुष्यक्रिया अपि भवति ब्रह्मणः क्रिया अपि भवति उभयथा अपि विद्यते प्रजापति प्रजासुता इत्यपि परक्रिया प्रजापतिकर्तृकमपि भवति अन्यदेवतादिकर्तृकमपि भवति अग्निरेव कदाचित् देवतानां कार्यं कर्तुम् अनिच्छन् कुत्रचित् निलीनः इत्युच्यते अग्निः देवेभ्यो निलायत इत्यपि अनन्तरं ते अग्निं पुनः आनेतुं किञ्चित् उपायं कृतवन्तः तर्हि कस्यचित् अग्निः न भवति मथनसमये तर्हि एवं करणेन भविष्यति इत्यपि श्रुतिर्वदति अतः परक्रिया नाम दृष्टान्तार्थं परक्रिया तत् करणानन्तरं न भवति श्रुतावेव मार्गत्वेन एवम् उक्तमस्ति विभिन्न उपायाः उक्ताः तेषु परक्रिया विश्वासदार्ढ्यार्थं विश्वासलम्बनार्थं भवति केनचित् कृतम् एतत् सफलम् अस्माभिरपि कर्तुं शक्यम् अनन्तरं पुराकल्पः पुरा ब्राह्मणा अभय सहस्रमयिता ददते इत्यपि कश्चित् राजा सहस्राधिकं दक्षिणाधिकं दत्तवान् तदपि परक्रियायां भवति एवं रूपेण पुरा ब्राह्मणा भैषो यदि दीर्घसत्रं कर्तुं प्रारभामहे सम्पूर्णं भविष्यति वा न वा इति भीतिरासीत् इति अनन्तरं तदर्थं ते किञ्चित् विज्ञानम् अभ्यूहितवन्तः अनेन विज्ञानेन केनचित् लक्षणेन ज्ञात्वा प्रारब्धं कार्यं सम्पूर्णं भविष्यति वा न वा निर्विघ्नं भविष्यति वा न वा इति ज्ञातुं किञ्चन विज्ञानं ज्ञातवन्तः तादृशं तदपि पुरा ब्राह्मणा भैषो व्युष्टिमेवावरुन्धे इति अनन्तरम् एवं प्रकारेण यदि क्रियते तर्हि कार्यं सफलं भवति मन्त्रेषु यज्ञेन यज्ञं यजन्त देवाः इति तानि धर्माणि प्रथमान्यासन् इति वचनं यज्ञेन देवाः यज्ञम् अयजन्त इत्यादयः पुराकल्पः बहुकालात् पूर्वं सृष्टिसमये एव इत्यर्थः पुराकल्पः इति कल्पादौ इत्यर्थः अनन्तरमेव अन्येषां सृष्टिरेव भवति अतः सृष्ट्यर्थमपि यज्ञं यदा क्रियते सृष्टानां यज्ञं विधीयते सृष्टिरपि यज्ञद्वारा भवति इति शक्यते एवम् अनन्तरं व्यवधारणकल्पना अत्र कश्चन यागः विधीयते यत्र वरुणः कस्मैचित् क्रुद्धश्चेत् वरुणस्य निग्रहात् वरुणस्य कोपात् जलोदरो नाम व्याधिर्भवति जनानां जलोदरो नाम कश्चन व्याधिः अस्ति तत्तु जीर्णशक्तिं हापयति तर्हि तेन खादितुं न शक्यते खादितुं न जीर्यते इत्यादि शरीरे क्लेशः भवति तस्य अपाकरणार्थं काचित् इष्टिः विहिता अस्ति तत्समये प्रजापतिर्वरुण अयाश्वमनयत् तर्हि प्रजापतिः वरुणाय अश्वं दत्तवान् सः तन्नैच्छत् सर्वेषां यादृशः अश्वः अस्ति तादृशः स्वस्मै न स्यात् स्वस्मै किञ्चित् बहु विशिष्टं स्यात् इति वरुणः ऐच्छत् इति अतः अद्याप्युच्यते एकतः श्यावकर्णाः अश्वाः वरुणस्य सविधे सन्ति इति बहुत्र तादृशदानय इत्यपि केचन वदन्ति इति पुराणेषु दृश्यते वरुणस्य कश्चित् विशेषः अस्ति इति ज्ञापयितुं तत्र देवेषु मध्ये यमस्य वरुणस्य च पाशः दत्तः इत्युच्यते यमपाशः एकः वरुणपाशः अन्यः यमस्य पाशः एकवारमेव प्रयुज्यते मरणसमये वरुणस्य पाशः प्रतिदिनं त्रिवारं प्रयुज्यते इत्युच्यते तदर्थमेव त्रिवारं सन्ध्यावन्दनं करणीयम् इत्यादि श्रुतौ अस्ति इमं मे तत्र उदुत्तमं वरुणपाश्मस्पदवाधमं विमध्यमग्यश्वथाय अथा वयमादित्य व्रतेतवानाय स्वादितये स्याम इति कश्चन मन्त्रः अस्ति तत्र उत्तमं पाशं मध्यमं पाशम् अधमं पाशं विश्लथय इति मन्त्रः प्रार्थयते तं तदर्थमेव अस्माकं त्रिवारं त्रिसवनं भवति तस्य कश्चन पाशः अस्ति इति कृत्वा तस्मै यत् कार्यं तत्र अश्रद्धा न स्यात् इति वक्तुं श्रुतिः एकाम् आख्यायिकां वदति तत्र प्रजापति वरुणाय अश्वमनयत् स स्वां देवतामार्चत स पर्यदीर्यत इत्युच्यते सः नैच्छते तद् मास्तु मम इति सः निराकृतवान् तर्हि ब्रह्मा चिन्तितवान्
कथम एनम् एतदश्वं ग्रहीतुम् अहं कथञ्चित् तस्मै प्रेरणां कुर्याम् इति तेन चिन्तितम्। तर्हि तत्समये कश्चन चतुष्कपालः पुरोडाशः ब्रह्मणा तत्समये होमत्वेन विहितः। तेन सह प्रीतः सन् अनन्तरं स्वीकृतवान्। वारुणान् चतुष्कपालान् निर्वपेत् इति विधिः। वारुणं चतुष्कपालं निर्वपेत् इति वक्तुं तत्समये किमभवत् इति तत्र एवमस्ति। यदि कश्चित् तस्मिन् यागे एतत् दक्षिणात्वेन अश्वः देयः, अश्वं यदि गृह्णाति तस्य एषः दोषः भविष्यति इति सामान्येन तत्र उक्तं। कश्चन कर्ता जलोदरव्याधिना पीडितः वारुणं चतुष्कपालं यागं करोति, तस्मिन् वरुणः प्रीतः भवति, एनं मुञ्चति, यः यज्ञं करोति तं वरुणपाशान् मोचयति। अपि तु तत्र दक्षिणा यस्मै दीयते स तावत् तस्य एतत् गमिष्यति। एषः दोषः यजमानं त्यक्त्वा प्रतिगृहीतारं प्रति गमिष्यति। कश्चित् तस्मिन् यज्ञे अश्वं गृह्णाति दक्षिणात्वेन, दक्षिणात्वेन गृहीतवतः प्रतिगृहीतुः एषः दोषः भविष्यति, तस्य तावत् जलोदरः भविष्यति इति सामान्येन अर्थः। तर्हि ब्रह्मा चिन्तयति एवम् उक्तं चेत् न कोऽपि दक्षिणां स्वीकरिष्यति, यतः मम मास्तु। Guruvarya, I'm sorry, I've completely lost the meaning. So, what is meant by Chatushkapala? No, that is, these kapalas are basically, they are pieces of, let's say, a pot kind of a thing. See, when you have an earthen pot, its small pieces are used as kapalas. That is, you don't directly heat up the purodasha. You can't put it inside the agni, because when you put inside the agni, it becomes havis. But before that, it should be made, it should be cooked actually. So to cook that, what one has to do is, in all the purodashas, on the Yajna Vedi, there are the bricks kept for the, let's say, in the square form. On the brick, directly also you cannot keep. So what you actually do is, you take some shreds, small pieces. They are called kapalas. The kapala is the smaller pieces of a broken pot. Then the number of them and the order in which they should be put is also specified. Eka kapala adharabhya panchadasha kapala paryantam asti. Vibhinna devatayaah kate. Eshu kapaleshu shritam. Anantaram tat shritam purodasham yajne homatvena asmabhi prayoktavyam bhavat. Tatra ashtakapala agneyam ashtakapālam aindravekādasakapalam vaishnavantrikapalam ityādi Vishnoh krite trikapaleshu agneh krite ashtakapaleshu इंद्रस्य कृते एकादशकपाल वैश्वानरं द्वादशकपालम् इत्यादि अस्ति। अत्र वरुणस्य कृते चतुष्कपालान् निर्वपेत्। चतुर्षु कपालेषु उपरि अधिष्ठित्य तस्य श्रपणं कृत्वा अनन्तरम् अग्नौ प्रक्षिप्यते। तादृशं कञ्चित् यागं सः ब्रह्मा चिन्तितवान्, अनेन एतत् फलं लभ्यते। तत्र तादृशसमये तत्र यावतोऽश्वान् प्रतिगृह्णीयात् तावतो वारुणान् चतुष्कपालान् निर्वपेत्। तत्र प्रतिग्रहीतुरपि किंचित् प्रायश्चित्तरूपेण एषा दक्षिणा स्वीकृता। दक्षिणाग्रहणात् यजमाने या क्लेशः आसीत् सः तमपि आगच्छेत्, तत् सः तस्य निवारणार्थम् एषः चतुष्कपालं वारुणं स्वयं कर्तुं प्रभवति। तेन किं भवति, दक्षिणातः लब्धः दोषः अपगच्छति। दक्षिणादानेन यजमानस्य दोषः अपगतः। तर्हि किमपि यथा अद्यापि दृश्यते, यदि नवग्रह होमः क्रियते तत्र तिलदाने फलमस्ति यजमानस्य अधिकम्, अपि तु तिलग्रहीतुः दोषः भवति। तेन किञ्चित् जपादिकं करणीयम् इति स्मृतिषु उच्यते। तद्वत् अत्राप्यस्ति, प्रतिगृहीतुः कश्चन दोषः भवति, तस्य निवारणार्थमपि उपायः उक्तः। एतन्नोक्तं चेत् न कश्चित् तत्र गमिष्यति, दक्षिणामेव न कश्चित् गृह्णाति इति भविष्यति। अतः उभयमपि विहितं। तत्र वाक्ये कश्चन सन्देहः, यावतः अश्वान् प्रतिगृह्णीयात् तावता वारुणान् चतुष्कपालान् निर्वपेत् इति मन्त्रः विद्यते। वारुणं चतुष्कपालं केन करणीयम् इति सन्देहः। यजमानेन वा प्रतिगृहीत्रा वा, येन अश्वः गृहीतः तेन वा। तर्हि तेन करणीयं चेत् तर्हि कुतः तत्र दक्षिणादानादपि क्लिष्टतरं चेत् न कश्चित् तत्र गमिष्यति। तत्र किमस्ति, एषः कञ्चित् आनीय
प्रतिगृह्णीयात् इत्यस्ति प्रतिग्राहयेत् इत्यर्थः यावतः अश्वान् प्रतिग्राहयेत् इत्यर्थः अपि तु प्रतिगृह्णीयात् इत्येव प्रयुक्तमस्ति व्यवधारणकल्पना तत् निश्चयः करणीयः कुत्रचित् वाक्ये संदिग्धं भविष्यति ब्राह्मणेषु मंत्रे सन्देहश्चेत् ब्राह्मणम् उपकुरुते ब्राह्मणे सन्देहश्चेत् किं करणीयम् अतएव तत्र व्यवधारणकल्पना तत्र मन्त्रेषु प्रथमः पक्षः द्वेधा पक्षः भवति तर्हि प्रथमः पक्षः कुत्रचित् स्वीक्रियते कुत्रचित् द्वितीयः स्वीक्रियते तत्र देवतायाः गुणपरामर्शात् द्रव्यगुणपरामर्शात् एवं तत्र उक्त उपाख्यानात् किंचित् ज्ञातव्यम् अस्माभिः निर्णयस्तु प्रकरणात् क्रियते न वाक्यात् क्रियते तदर्थं व्यवधारणकल्पना प्रथमपक्षे अर्थात् कः अर्थः तत्र एवम् अस्ति प्रतिगृह्णीयात् स्वीकुर्यात् इत्यर्थः स्वीकुर्यात् इत्येव साक्षात् अर्थः भवति ओ पक्षद्वयम् अस्ति पक्षद्वये सन्देहः यत्र सन्देहः तत्र पूर्वपक्षः उत्तरपक्षः इति वदामः किल प्रथमः सन्देहस्य कारणं किञ्चित् अनन्तरं तस्य समाधानार्थम् अन्यत् हेतु उपन्यासपुरस्सरं समाधानं तु दीयते तत्र कुत्रचित् प्रथमेव पक्षस्य तत्र केचन अपवादरूपाः पूर्वमुक्त एव विधिः अनन्तरं यद्भवति सः अपवादत्वेन एतत्तु एकः प्रकारः द्वितीयः पूर्वमुक्तस्य अपवादः द्वितीयः इति नोक्त्वा एवमस्ति एवं न स्यादिति इति अनन्तरं वक्ष्यते तत्र वाक्यविन्यासे पक्षद्वयं भवति पूर्वं सिद्धान्तवचनम् अनन्तरं तस्य हेतु उपन्यासः एकं पूर्वं सन्देहः अनन्तरं निर्णयः इति उभयमपि शक्यते कुत्रचित् एव सूत्रेषु अपि एवं दृश्यते कुत्रचित् पूर्वं सिद्धान्तसूत्रं भवति अनन्तरं तदुपरि सन्देहः अनन्तरं तेषां समाधानम् इति पूर्वमेव निर्णीतम् इत्येतत् तत्र प्रथमपक्षे एव स्वीकार्यः भवति कुत्रचित् इट इज gradually evolved in some cases we mention something and establish that through various question answers tarhi पूर्वमेव ज्ञातं पूर्वं निर्णीतं तत्र कः वदति इति अनुसारम् एतद् भवति यदा ब्रह्मा किञ्चित् वदति तत् पूर्वमेव निर्णीतम् अन्यैः प्रश्नः पृच्छ्यते सः समादधाति यदि देवाः स्वयं यज्ञं कृत्वा जानन्ति तर्हि तद्दिने मया उक्तं तेषां हुता दजायते गौरेव इति अग्निवायु सूर्य त्रयो मिलित्वा एकां गां सृष्टवन्तः इति तर्हि तत्र विवादः भवति कस्य होमात् सञ्जातम् इति ते अनन्तरं ब्रह्माणं प्रति गच्छन्ति इति भवति तत्र पूर्वं सन्देहः अनन्तरं निर्णयः कुत्रचित् प्रथमं निर्णयः उच्यते अनन्तरं तत्र विचारः क्रियते इति तत्र प्रथमः पक्षो वा उत्तरः पक्षो वा इत्यपि यत्र सन्देहः तत्र व्यवधारणकल्पना इत्यपेक्षितम् अत्र अस्मिन् वाक्ये प्रथमपक्षः अर्थात् कः यावत् अश्वान् प्रथमपक्षः इति अन्यः एतत् मन्त्रेषु दृश्यते प्रथमः पक्षः इति मन्त्रेषु दृश्यते कुत्रचित् प्रथमपक्षः एव ग्राह्यः इति एतत् लेफ्ट साइड कॉलम इज ओनली फॉर ब्राह्मणास् सो इन दिस मंत्र इट इज यावतोऽश्वान् प्रतिगृह्णीयात् प्रतिग्राहयेत् इति अस्यैव वाक्यान्तरम् अस्ति प्रतिग्राहयेत् यमेव प्रतिग्राही भवति इति अग्रे अस्ति यमेव प्रतिग्राही भवति इति प्रतिग्राहयति इत्यर्थः उत्तरवाक्यादेव तत्र सन्देहस्य निरासः भवति अत्र तु सन्देहः अपि तु एवं प्रथमपक्षोऽपि कुत्रचित् अस्ति इति सदैव सौम्येदवग्रासीत् इति पूर्वम् उक्तम् अनन्तरं केनचित् पृच्छ्यते असदेवेदवग्रासीत् असतः सज्जायत इति कश्चित् वदति नास्ति भोः सद्येव सौम्येदवग्रासीत् इति पुनः तदेव पुनः दृढीक्रियते तादृश तत्र प्रथमपक्षः भवति प्रथमं किञ्चित् उक्तम् अनन्तरं सन्देहस्य निरासः अत्र सन्देहादेव प्रारभ्य निर्णयः आगमिष्यति अतः कुतः प्रारभ्यते अत्र व्यवधारणकल्पना उभयथापि भवति इत्यर्थः व्यवधारणकल्पना उक्तेपि सन्देहः भवति गुरुवर्य go ahead. What is the meaning of vyavadarana? Clarification? No determination resolution determination निर्धारणं व्यवधारणम् इत्युक्ते वैशिष्ट्य स्थानं वा कोऽपि वैशिष्ट्य स्थानम् इति दीयते वा नास्ति अवधारणं वी प्लस अवधारणम् इस् एम्फसिस् emphasize something that is avadharana visheshena avadharanam where there is a scope for ambiguity then you decide based on certain
principles or certain niyamas. Okay. So you give certain nyayas to say, if you find such a conflict, resolve this like this. So when you resolve a conflict, that is vyavadharanam. This could have been this way or the other way. Then which way, how to decide? We do not have the rishis now to tell us. Then the Veda itself gives you the methodology to resolve conflicts. So in that case, vyavadharanam, visheshena avadharanam. There, actually it is the entire context. See, this has come in a place. Prakarana vishaye etadagachati. Ekena vakyena nasakyate nirdharanam. Bahuni vakyani militva ekam prakaranam bhavati. Tatra prakaranat etad nirdharaniyam. Prakaranat nirdharanam yada bhavati tasya vyavadharanam ityuchyate. तत्र आरंभ कथम अभवत् अन्ते कथम अस्ति मध्ये कस्य अभ्यासः भवति एवं तात्पर्य निर्णयार्थं केचन मार्गाः उक्ताः तेषाम् उपायानां प्रयोगेन अन्तिम निर्णयः आगच्छति तत्र विचार्य निर्धारणं व्यवधारणम् इत्यर्थः विचार्य निर्धारणं तदर्थम् उपायाः उपदिष्टाः so in the previous examples for parakriya purakalpah it was very clear, like sahasramayuta dadat yajnane yajnamanch devaha. It's all very clear there. But here, pratama pakshaha is one word. It is very cryptic. There is no context. Actually, no, I have not completed that. Yes, I have to take out the whole prakarana. Actually, it is not there in Yajurveda. This is there in the Artha Sangraha of Mimamsa. I just took that out to see to complete. Yes, this anyway. It has got a case where, for example, the kala. See, kala nirnaya itself. Yes, see, this has got multiple meanings, and that is why it just put as one word there. But see, for example, kala nirnaya, when something has to be done, the time, if you have an option, take Shukla Paksha. This is one way. See, Prathama Paksha, Uttara Paksha also refers to Shukla Paksha and Krishna Paksha. Now, all the Daiva Karyas are done in Shukla Paksha. All the Pitrika Karyas are done in the Krishna Paksha. This is one side. Now, suppose Shraddhadi, you have no choice. Then this does not hold there. So it also has a limitation. See, tatra Purvapaksha Udagayana Purvapaksha Aha Punyaheshu Karyani is one sutra. Ekam sutram asti Yajna Karyanam Krite Uttarayanam Prashastam Udagayanam Tatrate Purvapaksha Anantaram Ahaha Ratrau Nakaraniyam Anni Karaniyam तेषु च पुण्याहेषु करणीयम् इति एवं उदगेन पूर्वपक्ष आह पुण्याहेषु कार्याणि यज्ञोपवीतिना प्रदक्षिणम् इत्यादि सामान्येन यज्ञ परिभाषा भवति यज्ञ परिभाषायां यदि अस्माकं तत्र समयः विद्यते यदा कदापि कर्तुं शक्यं यथा उपनयन विवाहादिषु तर्हि उदगेने कर्तुं शक्यते पूर्वपक्षे कर्तुं शक्यते अन्ये कर्तुं शक्यते इत्यादि तत्र प्रथम पक्षस्य उत्तर पक्षात् किंचित् प्राशस्त्यं विद्यते तत्र यथा भीष्मः उत्तरायणार्थं प्रतीक्षां कृतवान् इति श्रूयते अस्माकं महाभारते तर्हि तस्य प्राशस्त्यं विद्यते अपि तु कश्चन दक्षिणायने म्रियते तस्य मोक्षः नास्ति वा इति पृष्टे अतश्च अयनेपि दक्षिणे इति ब्रह्मसूत्रे सूत्रकारः वदति ब्रह्म प्राप्नोति कश्चित् तत्र अनेन न किञ्चित् भवति उत्तरायणं वा भवतु दक्षिणायनं वा भवतु तस्य कालेन न किमपि अपेक्षा विद्यते यत्र अस्माकम् अपेक्षानुसारं कर्तुं शक्यता अस्ति तत्र एषः अस्माभिः स्वीकार्य अपि तु यत्र तन्नास्ति श्राद्धादिषु अस्य प्राधान्यमेव नास्ति यस्मिन् दिने करणीयं तस्मिन् दिने एव करणीयं भवति अतः सन्देहे प्रथमपक्षः इत्येकं कुत्रचित् पूर्वनिर्णयम् अनन्तरं प्रथमपक्षः यदि इदानीं वा तदानीं वा तर्हि प्रथमपक्षः एव उभयमपि शक्यं चेत् उभयं शक्यं चेत् एतदेव ग्राह्यम् इत्येकम् एवं सन्देहेषु कुत्रचित् पूर्वं सिद्धान्तः उच्यते अनन्तरमेव तत्र विवरणं दीयते अतः तत्तु मया द्रक्ष्यते अपि तु केवलं तत्र समापनार्थं मया तत्र योजितम् अस्ति अनेन न सम्बद्धः एतदन्यत् तदन्यत् अनन्तरम् उपमानम् इत्यस्ति सोमवल्लीमिव पूतिकाम् आदद्यात् पूतिका नाम काचन लता अस्ति सा सर्वत्र लभ्यते सोमलता बहुत्र न लभ्यते अद्यत्वे सोमलता नास्ति इत्येव जनाः वदन्ति न ज्ञायते न दृष्टमस्ति इत्यपि उच्यते
अपि तु सोमयागश्च करणीयः। तर्हि केन करणीयम् इत्युक्ते यत् पूतीकैर्वा पर्णवल्कैर्वा तञ्चात् सौम्यं तत् इति श्रुतिरेव वक्ति। अतः तस्य सोम अवयव सद्भावात् इति कारणम् उक्तमस्ति। सोमस्य अवयवाः बहुत्र औषधीषु लभ्यन्ते, अधिकतरम् अस्ति सोमलतायां। सोमलता अस्ति चेत् सम्पूर्णं सौम्यमेव तत्। अपि तु तद्यदा न लभ्यते तर्हि तत्र अंशतः सत्त्वमपि अपेक्षितं भवति। तद्वत् सोमवल्लीमिव पूतिकावल्लीम् आदद्यात् इति। प्रायः अत्र पादमात्रं सोमांशः अस्ति, सोमवल्ल्यां सम्पूर्णतया सोमत्वमेव दृश्यते। यदि सम्पूर्णतया नास्ति तर्हि अंशतः यत्र लभ्यते तदपि स्वीकार्यम्। अतः उपमानं सामान्येन अंशतः साम्यमेव सादृश्यमेव उपमानम् इत्युच्यते। सादृश्यं यत्र गृह्यते तत्तु अस्माभिः प्रयोक्तव्यम् इति। तत्र एवं तत्रैव अनेन एवं कृतं त्वमपि एवं कुरु इत्यपि उपमानार्थम् उपयुज्यते। यथा वसिष्ठेन किञ्चित् 51 रात्रं सत्रं वसिष्ठेन कृतम्, एकस्मान्न पञ्चाशमासते इत्युच्यते। वसिष्ठः एवं कृतवान्। तर्हि किं सञ्जातं? शत्रुजयः तस्मै लब्धः। शत्रुजयार्थी कश्चन वसिष्ठेन कृतं प्रमाणं भवति, अस्माभिरपि कर्तुं शक्यते। तर्हि वसिष्ठकृतमिव त्वमपि कुरु इत्यपि तत्र उपमानार्थम् उपयुज्यते। परकृतयः एवम् उपयुज्यते। अत्रापि शेनेन यजेत इत्यस्ति। शेन आकारेण तत्र साम्यम् आकारेण भवति। यज्ञवेदिकायाः आकारस्य शेन साम्यं भवति चेत् अध्वर्युः प्रभ्रियते सैव यजमानः। प्रभरणं नाम तत्र यज्ञे बहवः सम्भाराः स्वीक्रियन्ते, पूर्वम् अध्वर्युः स्वीक्रियेत, सः यथा करोति तथैव यजमानः कुर्यात् इत्यादि उपमानादिकम् अस्ति। अतः 10 प्रकारं ब्राह्मणवाक्यानि भवन्ति इति एकत्रीकृतं। तत् ब्राह्मणे 8विधत्वम् अस्ति इति सायणेन कुत्रचित् उक्तम्। एवं विभिन्नस्तरेषु भवति, तदपि द्रष्टुं शक्यते। अतः भवतु अग्रे एतदपि किञ्चित् कृतं। कर्मब्राह्मणं कल्पब्राह्मणम् इति विभक्तुं शक्यते। क्रियां विधत्ते किञ्चित्, कल्पं तस्य कृते उपयुक्तांशं किञ्चित् वदति। कल्पसूत्रेषु तत्र उपोद्बलक हेत्वादिकं हेतुनिर्वचन निन्दा प्रशंसादिकं यत्र भवति तत् कल्पे अन्तर्भवति। कर्मब्राह्मणं साक्षात् अनेन मन्त्रेण एतत् कुरु इत्युच्यते। तत्र कृते परकृतयः इत्यादि उपयुक्तम्। अतः एतत् अग्रे अहं गमिष्यामि। आगामिनि सत्रे एतत् किञ्चित् परिसमाप्य तत्र मन्त्रः एव स्वीक्रियते मया। तत्र एका पञ्चिका सम्पूर्णतया तत्र विहितमासीत् सिलेबस् मध्ये। एका पञ्चिका इत्युक्ते 5 अध्यायाः। 5 अध्यायानां बहु समयापेक्षा भविष्यति। एकमध्यायम् अहं ग्रहीष्यामि, 6ठम् अध्यायं पूर्वं प्रारभामि, अनन्तरं यावत् समयः लभ्यते तत् पश्यामः। एवम् आरण्यकः करणीयः, आरण्यकं भवति, उपनिषदपि स्वीकर्तव्यमस्ति। अन्यत् 6 सत्राणि अवशिष्टानि सन्ति। तेषु वयम् एतत् तृतीयमपि पश्यामः, ब्राह्मणम् आरण्यकम् उपनिषत् च पश्यामः। अनेन उक्तं तत् सुश्रुतेन भवद्भिः किञ्चित् यत् स्वयं ज्ञातमस्ति, किञ्चित् भवद्भिः लिखितमस्ति, तदपि मया द्रष्टव्यम् इति तेन उक्तं। तदपि कदाचित् कुर्मः। भवन्तः यद्यत् नोट् कृतवन्तः सम्यक् अवगतं वा न वा इति विषये तदपि कदाचित् प्रत्येकं यदि यू प्रेजेंट देन् मे बी I can comment on this. This is also possible. So we can keep some time for that, and then each one of you, if you have noted down something you want to at least verify or get it checked up, then yes, that we can do also. There is no problem. Both. अद्य अत्र स्थापयामि। भवतु। एतद् उपनिषदपि आगच्छति, शङ्करभाष्ये अस्ति। एतद् वदामि शङ्करभाष्ये तैः एवम् 8धा विभागः अस्ति इति कृत्वा तद् विवृतमस्ति। तदपि स्वीकृतम् अस्माभिः। यत्र यत्र यद्यत् लभ्यते, प्रतिज्ञापरिशिष्टे कात्यायनेन एवम् उक्तम् इत्यादि बहवः विद्यन्ते, तत्र एकत्रीकृते उपयोगाय भवति। एतत्तु यस्मिन् कस्मिंश्चित् वाक्ये लक्षणं दृष्ट्वा एतत् एवं प्रकारकः ब्राह्मणवाक्यविशेषः इति ज्ञातुं शक्यम्। तदर्थम् एतद् अपेक्षितम्। बहुधा श्रुतिरेव कृपया एतद् अस्मान् प्रति वदति, न केवलं मन्त्राः पर्याप्ताः। अत एव मन्त्रविवरणार्थं बहुश्रुतिषु एवं लभ्यते इति ज्ञातुम् एतद् अपेक्षितम्। तत्र यास्कः वदति बहुभक्तिवादीनिः ब्राह्मणानि भवन्ति। बहुप्रकारेण बहुविभागाः सन्ति, बहून् विभागान्
तत्र यास्कोपि वदति तत्तत् सन्दर्भानुसारं श्रुतिः यावता उक्तेन सम्यक् मनसि विषयः आगच्छति तावत्पर्यन्तं विभिन्नप्रकारेण श्रुतिः विवरणं ददाति तद् विवरणमेव ब्राह्मणवाक्यम् इति ज्ञातव्यम् इत्यर्थः। तदा मन्त्रब्राह्मणयोरेव ग्रहणं भवति अपि तु उपनिषदामपि ब्राह्मणे अन्तर्भावः शक्यते कर्तुं केवलं मन्त्रब्राह्मणयोर्वेदनामधेयम् इत्युक्ते आरण्यक उपनिषदामपि ब्राह्मणे एव अन्तर्भावः भविष्यति तदप्युक्तं कात्यायनेन तत्र अधियज्ञम् अधिदैवतम् अधिभूतम् अनुवचनं परकृति पुराकल्पः इत्यादि यज्ञसम्बन्धी किञ्चिदस्ति आध्यात्मिकं किञ्चिदस्ति आधिदैविकं किञ्चित् भवति तत्सर्वमपि ब्राह्मणेष्वेव अन्तर्भवति इति तत्र एवं विवरणमस्ति विधिः निन्दा प्रशंसा अस्ति तद्विहाय अध्यात्मम् अधियज्ञम् अधिदैवतम् अधिभूतम् अनन्तरम् अनुवचनं परकृति पुराकल्पः सृष्टिः इत्यादयः ब्राह्मणेषु उच्यते एतत्तु ज्ञातव्यम् अवश्यम् इति कृत्वा मया एकस्मिन् कक्षायां केवलम् एतद् कृतमस्ति भवतु नाम अग्रे मन्त्रं गृहीत्वा किञ्चित् पश्यामः so Guruvarya, so if you look at the Vedas, like the Vedas have different shakas like Krishna Yajurveda, Shukla Yajurveda, etc. Now but the Brahmanas don't have don't have shakas, right? Yes, no. See, may not be as many shakas of Samhitas as Brahmanas. See, the number of Samhitas and Brahmanas need not match. But every Veda has got, see, X number of Samhitas and Y number of Brahmanas. X is not equal to Y. That may be there. Okay. But yes, each Veda has got multiple Brahmanas also. It's not that only one Brahmana is there. See, if there are 10 Samhitas, maybe 3 Brahmanas, even that is okay. See, what happens is the Kriyas are common across the Shakas. So the Brahmanas are related to application, understanding, and then, getting clarity on that. See, these mantras remain more or less common across Shakas. So, for X number of mantras, if explanations are required, in different Shakas, one can come back. For example, Purusha Sukta is there in all Shakas. Purusha Sukta related Brahmana is there in 1 or 2 places. That is sufficient because Purusha Sukta is Purusha Sukta. What it deals with is common across the Shakas. So, this Brahmana is in such a way that it does not leave anything unexplained. But explanation of multiple similar things can be found in different shakas. Brahmanas may not every time explain that. Okay. So if you take the Rigveda, as many Brahmanas as Samhitas, that is what it is. Okay. So if you take the Rigveda, like we have Aitareya Brahmanas, I said. See, Aitareya Brahmana and Kaushitiki Brahmana. We have 2 Brahmanas. Kaushitiki is the other one that we have. Okay. So in Yajurveda also that way, see, we have the Maitrayani Brahmana is there. Kataka Brahmana is there. Apart from Taittiriya Brahmana, there are a number of shakas and different shakas have got Brahmana portions. Maybe that all shakas initially had, it is also possible. But many shakas can share a Brahmana. That is what I am basically saying. Different shakas of the same Veda can share a Brahmana so long as those mantras are explained with the variations also. That is all what is needed. See, if only one word is different, then there is a vikalpa, this or that, like that. So if this is said, this is how it is, if that is said, that is the meaning. Then you don't need one full Brahmana for that sake alone. So that is how the numbers of Brahmanas are little less than the number of Samhitas that we have. Okay. So now if you take they cover the portions, the applications required in different shakas, they cover them. Okay. So now if you take the Aitareya and Kaushitaki, they are not, I mean, they are not completely covering the same Vinyogas, right? See, in fact, you might find something in... There are 21 Samhitas of Rigveda. We only have 2 now. Shakalya, Bhaskala, we have Shankayana can be there, Ashwalayana can be there, different Samhitas. For all the Samhitas, we have 4 Brahmanas. See, 21 Samhitas, 4 Brahmanas for Rigveda. Today we have 2. See, what has happened? Samhitas are lost, Brahmanas are lost independently, not connected to them. So this Samhita is available, its Brahmana is not there. Some other we have a Brahmana, we don't have a Samhita for that. This is also possible. There is one, in lighter vein, 2 fellows went with a chariot to a forest. Raja, Mantri cha, Ubhav gatav, Vanam prati, Rathena gatavantah. Tatsavye kimabhavat, tatra Davagnihe asid. Davagnihe, Vane Davagnihe asid.
झटिति पुनर्निवर्तितं न शक्यमासीत् कथञ्चित् उभौ आगतम् उभौ तावत् तस्मात् निवृत्तम् अपि तु एकस्य रथः दग्धः अभवत् अन्यस्य अश्वः नष्टः अभवत् तर्हि एतैः एवं कृतं यस्य रथमस्ति यस्य अश्वः विद्यते तस्मिन्नेव उभौ आगतौ इति नष्टाश्व दग्धरथन्यायः इत्युच्यते नष्टाश्व दग्धरथन्यायः संहिता ब्राह्मणेषु कुत्रचित् एवमपि विद्यते कस्याः शाखायाः संहिता अस्ति अन्यस्याः शाखायाः ब्राह्मणमेव विद्यते शक्यते भवितुम् तत्र नष्टाश्च दग्धरसन्यायेन पूरणीयम् इति महाभाष्ये उच्यते अपि तु एवमपि कदाचित् कुत्र कस्य प्रचारः कियन्तः जनाः सन्ति केषां कीदृशी श्रद्धा इत्यादि बहु कारण अपेक्षया किञ्चित् कुत्रचित् अस्ति किञ्चित् कुत्रचित् नास्ति एवं भवति बहूनां लोपस्तु दृश्यते लोपः दृश्यते वेदवाङ्मये लोपः एकरूपः एकप्रकारः नास्ति अतएव Guruvarya, one question. So these brahmanas are basically after the rishis who wrote them, right? That's why we have so No. Yeah, that is what I think I was covering in one of those slides. See, there are some people who hold it. There is a sequence. Initially, mantra should be there. Then someone should have tried it. Then after someone should have said. So the later ones are created by rishis. Okay, this is the Okay, please note slide number 80. This specifically is trying to say. In the first class we mentioned Vedas are all eternal. Now Vedas include Brahmana. That is the fundamental question. Do Vedas include Brahmana or not? They only include mantras or samhitas is the first view. In fact, today all Westerners hold the same view. For the same reason, there are so many names given, so many people have mentioned, I have tried this, you do this kind of. So, but this is one of the ways of explanation and not that it happened this way. And it has a chronology. So the whole idea is whether out of compassion to all of us has put in 100 different ways of explaining something, but all simultaneously. But to make it interesting, bring in players, bring it, make it dramaticalized. What happens is you try to understand. Somebody is now trying to talk to somebody. Somebody is opposing somebody. Somebody is doing something, etc. This is to get you the concept clear into you. The way the methodology employed is as good as a mythology kind of thing. Let us say today somebody can have a Sthala Purana. I create a new temple tomorrow and then try to write a Sthala Purana for this and say this is found in Brahmanda Purana somewhere or somewhere in the Mahabharata kind of. It is not like that. So both are possible. The doubt is based on today's situation. But Veda, while beginning itself, it can actually anticipate the levels of people who would come at different times. Number one. Number two, there are yugas also. See, Krita Yuga, you don't require certain way of saying something. For example, if you are staying in Mathur, kind of a place where there are daily Agnihotradam, there are yajnas being conducted, you will understand many of the Vedic words automatically because they will be using it in actual practice. See, bring that Mekshana. Somebody says, what is this Mekshana? Nobody will know. Mekshana is a stick used to stir something which is actually boiling. Now, Mekshana word means nothing to somebody. But even a child understands this and brings this. This is because the familiar environment is existing. Now, the environment is not familiar. What does somebody do? Vedas actually anticipate every kind of such situation. There will be a time nothing will be known to somebody and start from the scratch. But it is not done afterwards. This is the entire Srishti is pre-planned in which the Dharma will have a reduction. Krita Yuga will have this much Dharma, Treta Yuga less, then Dwapara still less, Kali Yuga much less again. But for all of this, in the beginning itself, the entire thing is universally decided. So things are put as though they have happened later, as though there is a time scale, which is not there. It is simply because in the Vedas itself, Brahmanas are mentioned. That is why I said in the Brahmajna Prakarana, the previous one also, Yad Brahmanani Itihasan Purana Nikalpan Gatha Narashakamsi, and these are to be recited every day also in the Panchamaha, which means there is no time lag between them. They are all coexistent, coeval, but each one has a different purpose. You get something, use something else to get the clarity,
or use something for discussions, etc., understanding it clearly, or use something to explain to somebody else. These are kind of things. So, Brahmanas are not written by rishis later after the mantras came. See, it is always difficult. Ramayana, 24,000 slokas are written by Valmiki. Now, did he compose the first sloka first? After teaching that, did he compose the second sloka? Then teaches this, then third sloka, etc. The entire thing is simultaneous. You cannot utter 21,000 slokas at a time because you have a physiological limitation. Unless the first letter is over, the second letter cannot be pronounced. Agree also, akara, gakara, nakara, ikara, visarga. So you have to go in that sequence. This sequence is a limitation imposed by the physiology, not because the words don't exist. See, after you say ah, only gakara does not come. See, if you don't say ah, ga will not be there, is not the question. But then it does not mean, oh, you did not utter gakara. What does it mean? So the whole point is something exists. Like one example he had given in the Tiraschino Vitato Rashmiresham, the Sayana Bhashya. When sun rises, just at one moment, sunrise moment, the entire world is, bright. That's all. Then it does not go step by step, atom by atom, centimeter by centimeter. It does not have to go. But to realize it is there everywhere, you have to travel all the places and confirm. Yes, okay. The sun has risen every place. See, if somebody has to confirm, someone has to go all through the globe and then find, okay, sun has risen everywhere. Okay, sun's rays are there. Okay. So there are two things. One is existence. Second is explanation. The explanation requires a lot of sequences. That does not decide the existence of something. It does not get created when we explain. That's what I am saying. When a story is said, it does not mean that after this fellow was born, that story was explained. In the Loka, it happens. From Veda only Srishti. That is what we say. The entire Srishti is hidden in the Vedas already. Without which we cannot create something. Not even any new word. Even naming is not possible. Everything would be already there in some place. See, Janamedya also, there is one story of Janamedya and Aitreya Brahmana. In Janamedya's yajna, he gave these dakshinas to people. So people write, after Janamedya only Aitreya Brahmana was written. And this is Bankam. See, ultimately, there, the mantra has some word for which the explanation is in the Janamedya yajna, this is how it is done like. So, the explanation is different. Elucidation is different. Existence is different. So, yeah, that point, of course, I think we should be clear. It looks difficult to understand simply because we have no other parallel. This is one very, very important. Sakalayatara Vilakshana. In fact, in the Ramanuja's words, in Ramanuja Shankara, in the Brahma Sutra Bhashya, see, it is difficult to understand Brahma because it is entirely distinct from everything else that we know. Sakala Itara Vilakshana. So, yeah. So, Mahodaya, Guruvar, is that the case with Upanishads also, right? Yes, the yes, Vedantas yes. Simultaneously they have come? Yes. All Vedas, all Samhita, Brahmana, Aranyaka, Upanishads were all there eternally. They do not get created at all. Nitya, see, Vedas are Nitya and Apaurushaya. There is no author, there is no one who created this whole thing. So, even when you call the name Vishwamitrasya Suktam, this is propagated by him. We said it is only by pravachana. See, somebody uses something very predominantly, very effectively. And because of that effect, he is given a recognition. Let it be known by his name. See, this is like, let this be henceforth known by his name. That is the way it is. It is not that he created. He contributed maximum to, let us say, its understanding, its application, utility kind of thing. Otherwise, every Vedic letter. So, Upanishads also. Not, we are going to come to Aranyaka Upanishad, they are all coming under Brahmana actually. That is why I said, in the Sutra, there are only two types. Veda is Mantra and Brahmana. Mantra Brahmana or Veda Namadhyayam. So, that Brahmana includes Aranyaka and Upanishads also. So, that is where actually the Westerners were very effective in trying to tell our people. Someone is not informed well. Then you can go and tell him, no, there is a name of your... Sorry? No, here one more question. So the yugas, right? Like Treta Yuga, like all the yugas are also, like, I know time is cyclical. That's what they say. But so is it not like yugas coming one after the other? That there also that time limitation is not there. Correct. See, because complete.
the Puranas, right? This happened in Treta Yuga, this happened in Dwapara Yuga. We have Mahabharata happening there. So is that, so there is a sequence, right? No, For Bhagavatam and all those sequence is for stories. events. See, there are two things. Let us be very clear. Events take sequential time. It is necessary. Events require sequential time. Vedas also mention, say, Kritaya Sabhavinam, Tretaya Adinava Darasham, Dwaparaya Vayesadam, Kalaya Sabhasthanam. Krita, Treta, Dwapara, Kali is mentioned in the Vedas also. For each one of this, see, this is the sequence, this is how it will come, this will be the degradation of the dharma, etc. See, I am saying time as a concept is eternal, but time as a utility, time along with something else, it is called an upadhi. Time can also be an upadhi. Then Krita Yuga, Treta Yuga, Dwapara Yuga, etc. Even day and night itself is one upadhi of the time, where if sun is seen, you call that period as the duration as daytime. If sun is not seen, you call that duration as night time. Duration remains, the time remains the same, but the time has some other things. See, the entire universe has got multiple actors. Time is one common actor for all of them, but time is also related to those and then talked about. See, for example, birthday. Is there something like a birthday in the time as a concept? There's nothing like birthday in time per se. But time has got certain kinds of, based on sun's movement or different planets' movements, etc. You reckon something, keep a reference, then of course you talk about, then that becomes a finite thing. Now the infinite thing cannot be as it is known. It requires certain reckoning, certain frame of reference with which we associate. Now the association has got different events, different objects, then time associated with them. See, for example, it was my bad time, somebody says. In time as a concept, is there bad time, good time? The same time which is bad for somebody can be good for the other person. Very same time. Now, how do you apportion it? How do you qualify this? Is it good or bad? It's not in absolute terms. So what happens is, there is one concept which is pervasive, something else which is finite. Now this finite and the pervasive thing are put together. That's also an actor in the whole thing. See, in fact, Sita tells Anjaneya, see, I became foolish to go after that, deer which looked like golden, knowing very well there can't be a golden deer. So it was just my folly. She simply says, because of my mistake, now Rama has to put in so much of efforts to locate me where I am and all that. But then this can happen is something, that is what is mentioned. See, the Puranas, etc. tries to help us. See, there are ways of understanding nature. Nature is not very easy to grasp. So to grasp the concepts, what somebody does is associate them with things that we are familiar with. See, things that are familiar, if they are associated with something, okay, these are known, this is unknown. So from the known, we slowly move to the unknown. Now, this unknown can be finite, infinite, it can be good, bad, etc. depending on our own tendencies, our own, let us say, karma, etc., our own samskaras, our own viewpoints, things like that. So the same thing is got differently by different people is possible. Now, that is also explained in this video. Sattvika, Rajasa, Tamasa, the differences are all mentioned there. You want to kill your enemy, yes, there are yajna meant for that. You want to win over an enemy, yes, there are yajnas for that. But you want to get rains, you want to get happiness, you want to get harmony, there are also yajnas. Who will do what is depending on what somebody values as something. Okay, so time keeps moving. That is one side. That is the Srishti Prakriya is happening. Time as a concept also is constant, single, infinite, and universal. That is also there. So the universal part has no relation to anything else that way. Even Mahapralaya requires time. Mahapralaya was a duration alone. But time has no value. See, no one is reckoning there. There is no clock. There is no daytime, day and night, etc. No one to use that. So the utility, if it is not there, that is why that Nasadiya was quite enigmatic for a very simple reason. Are we able to envisage? Can we imagine such a scenario where nothing existed, not even space, no Vyoma, space also is not there. How does somebody imagine?
but it is true. From there things happen. This is what Shruti says. Then you have to relate to something that is known today, then go back, keep on extending this. At some point, okay, give up this, assume this, take this as the thing. Yeah, so it's little difficult to get, I understand. It is difficult for today's people because they are not trained like that. They are not trained to logically think. See, basically this pramana, prameya is not there in any of today's education at all. Prameya jnana based on pramana. Manadhina meya siddhi. This is the crux. This is the foundation of entire traditional learning. Manadhina meya siddhi. Pramana based prameya jnana. Now, pramana is source of knowledge. In the source of knowledge, Vedas are the biggest source of knowledge. And if you do not have that approach, it does not match. So somebody is trained in the modern scenario. In fact, it requires a lot of unlearning before somebody can relearn the proper way. We have learned something which is not the right way. So we need to unlearn all that, wipe out everything, make a clean slate, and start relearning the way the Arsha Parampara was. It is difficult midway, so we find it tough at times. And of course, there are objections and there are partial truths, half truths, and then half lies, full lies, etc. There are various varieties of them related to Vedas, so that confuses people. Okay. It looks convincing, but then ultimately it is anyway confusing. And, yeah, it requires lot of manana. Ultimately, what requires is lot of contemplation. स्पष्टार्थमेव ब्राह्मणेषु मन्त्राः न भवन्ति वाक्यानि so there won't be mantras in brahmanas. Yeah, they will be quoted. See, brahmanas will quote mantras. That is ityaha is there generally. Ishet orje tvetyaha. For this mantra, this is the explanation. Like per se, brahmanas do not have. They are already put under the samhita category. But for which mantra are we giving explanation? That is called pratika grahana. You pick out the initial portion. For this, I am explaining. But I will get into this. The Brahmana, when I take up next class, the very first vakya will start with saying, okay, this is the mantra which you are explaining. Then, of course, it will give the story about it, the question answer, Purvapaksha Siddhanta, all of that. Yeah, it will only take the beginnings. It will only quote that is called pratika. That is Tatsa Viturvarayam Nimityaha. You take Tatsa Viturvarayam, how is it going to be explained? Yeah, that will be there. So it has to show you the beginning of which mantra we are now talking about. Yeah, but it won't repeat the mantra again here. But Brahmanas do not have swara. In most Brahmanas, except Taittiriya, no Brahmana has swaras. Even Aitareya Brahmana does not have swaras. Okay, that is one of the other important points. It only explains in, like colloquial Sanskrit kind of thing. It just tries to see there is no swaras here. You don't have to decide the meaning. Taittiriya it is difficult. Taittiriya we have to use that. But Taittiriya there is a reason. See, unless one Veda has all of them, including Upanishad, we have swaras there. See, this Chatusvarya, Udatta, Anudatta, Sarita, Pratyaya is there, including Taittiriya Upanishad. Only Taittiriya Upanishad has. Ishavasya has. Ishavasya is part of Samhita itself. Ishavasya Upanishad is part of Vaishnava Samhita. It is the last prashna of Samhita there. So Ishavasya has swara. Taittiriya has swara. And of course, Mahanarayana is part of Taittiriya. Taittiriya Upanishad, Mahanarayana Upanishad has got swara. Taittiriya Shakha has got even Aranyaka. We have for all the four. Samhita, Brahmana, Aranyaka, Upanishad. One single Shakha that has somehow lived. And fortunately, it has got many followers today. But the whole of Vedic community today, easily 60% of them are Taittiriya Shakhis. And there are hundreds of texts available. Yeah, but otherwise, Brahmanas do not have swaras also. In fact, the Saswara mantra is taken without the swara to just say, this is what I am talking about. Then the explanation is given. In Taittiriya Brahmana, this is not true. In Taittiriya Brahmana, swara is there, including the Ityaha also. And of course, the Taittiriya Samhita also has got Brahmana. There is a mix-up. The portion named as Brahmana has got mantras in Taittiriya. The portion named as Samhita has got a lot of Brahmana. See, there is one full kanda in Taittiriya Samhita which does not have a mantra at all. Sixth kanda, the entire Somayaga part, it is just Brahmana portion. But it has got Ityaha, it has got explanation. But because it is called as Samhita, it has got Padapatha. And Krama is there. And then we also have Jata, Ghana, etc. So that is again, what means one place, one example is left in the whole of Vedas, that across all the Vedic types, across the janas, you can have the swaras. But it is not there in any other shakha, including Aitareya. We will not have swaras in the Aitareya.
Mantras as Swaras, but their explanation only is there in the Brahmana here. So mantras generally is not expected in Brahmanas, with the sole exception of Taittiriya. Guruvarya, Taittiriya is Yajurveda? Yeah, Krishna Yajurveda, yes. So, okay, you have Krishna Yajurveda. Within that, you have Taittiriya. Like, what is the breakdown within Krishna Yajurveda? Yeah, we have Kathaka, Maitrayaniya, Kapisthala, etc. See, there are 86 shakhas. Yajurveda has got 101 shakhas. 15 of them are Shukla Yajurveda. Shukla Yajurveda is by Yajnavalkya. So that has got Kanva, Madhyandana, etc. Those kind of shakhas. Then other 86 are called Krishna Yajurveda. Krishna Yajurveda is predominantly, it is also synonymously called as Taittiriya, because Taittiriya is the maximum among the Krishna Yajurveda. But we also have Maitrayaniya, Kathaka, Kapisthala, Hiranyakeshiya, Satyashadha, etc. Various kind of such shaka. Yeah, we have those lists anyway. Only 41 have been traced, but it is difficult in a course like this. A very limited duration, it is difficult to go through. In fact, that book, if somebody can go through, that has a very, very good introduction. All four Vedas, that Kannada book has got a good explanation. About 400 pages of introduction is a very, very valuable treasure of information there. Yeah, but it is only language is a limitation. Yeah, it's already 8:30. Yeah, I think we should close. Yeah. Dhanyawadaha, Guruvarya.